श्री गुरुभ्यो नमः। परमादरणीयान् विदुषः भार्गव महोदयान् भट्ट महोदयान् अन्यांच नवोदितान् प्रणम्य अद्यतनं व्याख्यानं आरभ्यते। ह्यस्तने व्याख्याने अतीतानागते घटे यदि वृत्ति रूप ज्ञान जन्य आवरण भंगाश्रयत्वं न अंगीक्रियेत तथा सति यथा जानामि इति प्रयोगस्य आपत्तिः। प्रयोगस्तु यथा पूर्वं जानामि इति इष्यते, किन्तु घटस्य अवर्तमानता दशायां घटेन साकं इन्द्रियार्थ सन्निकर्षाभावात् अन्तःकरणस्य परिणामात्मिका वृत्ति वर्तमानकालिकी न वर्तते। अतः घटस्य घटे विद्यमानस्य आवरणस्य भंगः न जातः इति कृत्वा यथा पूर्वं न जानामि इति प्रयोगस्य आपत्ति स्यात्। अस्याः आपत्तेः वारणाय वैयाकरणैः अतीते अनागते च घटे आवरणभङ्गाश्रयत्वं अङ्गीकरणीयम् इति उक्तम्। तत्र घटस्य अवर्तमानतादशायां तत्र आवरणभङ्गाश्रयत्वं यदि स्वीक्रियेत तथा सति नष्टेऽपि घटे घटः जलवान् इति प्रयोगापत्ति स्यात्। अतः घटः यदि न विद्यमानः चेत् तत्र कथम् अङ्गीकर्तुं शक्यते? तदा वैयाकरणः समाधानं दत्तवान् यथा नैयायिकैः अतीतघटे ज्ञान विषयताश्रयत्वं अंगीक्रियते, अनागत घटे ज्ञान विषयताश्रयत्वं अंगीक्रियते। तद् अस्माभिः वैयाकरणैरपि अतीते अनागते घटे आवरणभङ्गाश्रयत्वं अंगीकरिष्यते। तदुपरि नैयायिकानां पक्षतः दृष्टान्तसंगतिः दृष्टान्तभावः अत्र न संभवति। कुतः इति चेत् तैः तेषां नयेपि अयं प्रश्नः वर्तते,
घटध्वंसः जातः खलु घटः नष्टः घटध्वस्तः घटः ध्वस्तः इति प्रतीति साक्षिकः प्रध्वंसाभावः अंगीक्रियते। प्रध्वंसाभावस्य प्रतियोगिता कुत्र अस्ति? प्रतियोगिता वर्तते प्रध्वंसाभावस्य प्रतियोगिता। घटस्य प्रध्वंसः जातः चेत् प्रध्वंसाभावस्य प्रतियोगिता कुत्र अस्ति? घटे इति वक्तव्य। एवमेव भवति घटनिष्ठ प्रतियोगिता निरूपकः प्रध्वंसाभावः, एवं भवति खलु। किन्तु इदानीं घटः प्रध्वस्तश्चेत् प्रतियोगितायाः प्रध्वंसाभावीय प्रतियोगितायाः आश्रयः घटः कथं भवितुम् अर्हति? घटः न विद्यते खलु, तर्हि प्रतियोगितायाः आश्रयः घटः घटस्तु नष्टः। प्रत्यक्षप्रमाणेन अस्माभिः दृश्यते घटः नष्टः वर्तते चेत् प्रतियोगितायाः आश्रयः घटः कथं भवितुम् अर्हति? अमुं विषयम् आदाय एकदा सभायां नैयायिकानां गोष्ठ्यां चर्चा जाता। तर्हि नैयायिकैः समाधानं दत्तं, प्रतियोगिता एतादृशस्थले प्रतियोगिता विषयता अनियोगिता प्रकारता प्रकारतायाः कालरूपत्वम् अङ्गीक्रियते। अतः कालरूपत्वम् अङ्गीक्रियते चेत् कालावच्छिन्नत्वं तु अस्ति। कालः सर्वस्यापि जन्यपदार्थस्य अवच्छेदकः, जन्यानां जनको कालः जगताम् आश्रयो मतः। अतः एतत् कालावच्छिन्नः घटः, एतत् कालवृत्तित्वविशिष्टः इत्युक्ते एतत् कालावच्छिन्नः घटः, एतत् कालावच्छिन्नः घटः, अपरकालावच्छिन्नः घटः, उत्पत्तिका कालावच्छिन्नः घटः, एवम् उच्यते खलु। तर्हि कालः प्रतियोगितायाः कालरूपत्वम् अङ्गीक्रियते। सः कालस्तु घटे नास्ति, किन्तु अन्यत्र तु वर्तते, कालस्तु नित्यः वर्तते। अतः प्रतियोगितायाः विषयतायाश्च कालरूपत्वेन तस्य आश्रयः अन्यः जन्यपदार्थः सम्भवति। किन्तु भवद्भिः वैयाकरणैः आवरणभङ्गस्य कालरूपत्वम् इति तैः तत्र समाधानं दत्तम्। तद्रीत्या यदि अत्र विचारः क्रियेत, सत्यं घटेन साकं सम्बन्धः न वर्तते, यः घटः नष्टः तेन साकं सम्बन्धः नास्ति, किन्तु अपर तस्य कालस्य अपरेण घटेन साकं तदानीं यः घटः वर्तमानः वर्तते तस्य कालस्य तेन घटेन साकं कालिकसम्बन्धस्तु अस्ति, कालिकसम्बन्धः वर्तते, कालस्तु एवम्। आचार्य, प्रतियोगिता नष्टे घटे इष्टा इत्युक्ते प्रतियोगिता घटत्वावच्छिन्ना एव इष्टा खलु? तद्घटत्वा यथा घटाभावः इत्युक्ते प्रतियोगिता घटनिष्ठ तदव्यक्तित्वावच्छिन्ना प्रतियोगिता न विवक्षिता वर्तते, अपि तु घटत्वावच्छिन्ना प्रतियोगिता एव विवक्षिता। घटाभाव इत्यस्य परिष्कार घटनिष्ठाया प्रतियोगिता, तस्याः प्रतियोगितायाः अवच्छेदकः धर्मः कः? घटत्वम्। तर्हि घटत्वावच्छिन्न घटनिष्ठ प्रतियोगिता निरूपकः अभावः इति बोधः भवति खलु। इदानीं यः घटः नष्टः तस्मिन् घटे कालावच्छिन्नत्वं मास्तु, किन्तु इदानीं यः घटः वर्तमानः वर्तते तस्मिन् घटे तु कालावच्छिन्नत्वम् अस्ति, तर्हि घटत्वमपि वर्तते। तर्हि इदानीं घटत्वावच्छिन्न घटनिष्ठः कालस्वरूपा घटनिष्ठा कालस्वरूपा या प्रतियोगिता, सा प्रतियोगिता जाता इति कृत्वा तैः समाधानम् उच्यते। वेदप्रामाण्यं नैयायिकैः स्वीक्रियते, तर्हि कालस्य नित्यत्वं
केन वेदवाक्येन प्रमाणितमस्ति इदानीं वदामि येषान्ते कालस्य नित्यत्वं वर्तते आकाशस्य नित्यत्वं वर्तते शब्दस्य नित्यत्वं वर्तते प्रकृतेः नित्यत्वमस्ति अथवा अन्य पदार्थस्य नित्यत्वं वर्तते तर्हि इदानीं सः कालः सा प्रकृतिः स शब्दः तद् आकाशं ब्रह्मरूपम् ब्रह्मणः नित्यत्वं ब्रह्म सत्यं जगन्मिथ्या इत्यादि श्रुतिभिः ब्रह्मणः नित्यत्वं तु उक्तमस्ति खलु वैयाकरणे ही शब्दस्य नित्यत्वं उच्यते खलु अनित्यत्वं कस्यापि न स्यात् किल ब्रह्मस्वरूपं यदि ब्रह्मस्वरूपत्वम् अस्ति चेत् कस्यापि अनित्यत्वं इष्टमेव न तर्हि नैयायिकैरेव पृथिव्याः भेदः द्वेधः तर्हि पृथिवी ब्रह्मस्वरूपा नास्ति पृथिव्यादिचतुष्टयं ब्रह्मस्वरूपं नास्ति नास्ति इत्युक्ते कार्यरूपा पृथिवी कारणरूपा इत्युक्ते परमाणुरूपत्वम् अङ्गीक्रियते चेत् सः परमाणु अपि ब्रह्मस्वरूप एव ईदृश्य निरूपणे वेद प्रामाण्यम् अस्ति वा अस्ति अस्ति खलु ब्रह्म सत्यं जगन्मिथ्या ब्रह्मणः सत्यत्वे प्रामाण्यम् अस्ति एवं यः परमाणुरूपस्य नित्यत्वे परमाणुरूपत्वेन पृथिव्याः नित्यत्वे प्रामाण्यं भवति वा इदानीं येषान्नये ब्रह्मणः नित्यत्वं वर्तते एवं खलु तर्हि सर्वस्यापि प्रपञ्चस्य कारणं किम् अस्ति कारणं सत्यं ब्रह्म अस्ति कारणं ब्रह्म वर्तते इदानीं सत्कार्यवादिभिः सर्वस्यापि कार्यस्य नित्यत्वम् उच्यते खलु सत्कार्यवादे कार्यं सत् वर्तते खलु तर्हि कार्यं कार्यात्मना सद् वर्तते कारणात्मना वा कारणात्मना कार्यं सद् वर्तते इति वक्तव्यं यदि तदिरित्या घटः कारणात्मना ब्रह्मात्मना यदि सत्यमस्ति चेत् वेदान्तीनाम् अन्येषामपि तन्मतम् इष्टमेव कारणात्मना सत्यत्व तद्वदेव यदि परमाणुः कालस्य आकाशस्य यदि नित्यत्वम् उच्यते कारणात्मना नित्यत्वम् अस्ति चेत् इष्टापत्तिः तत्र वेदप्रामाण्यं वर्तते आम, आम. यदि कार्यात्मना नित्यत्वम् उच्यते तत्र वेदप्रामाण्यं नास्ति तर्हि यैः आकाशं नित्यं कालः नित्यः इति यैः उच्यते तेषाम् अयम् अभिप्रायः कारणात्मना कालः नित्यः सर्वोऽपि पदार्थः कारणात्मना नित्यः इति एवम् एवम् इष्टमेव खलु इष्टं वर्तते तस्मात् इदानीं कालः अपि नित्यः कालः धन्यवादः इति तर्हि इदानीं कालस्वरूपत्वं प्रतियोगितायाः विषयतायाः वक्तव्यम् इदानीं दृष्टान्तासङ्गति दृष्टान्तदार्ष्टान्तभावस्य असङ्गतिः कुतः वर्तते इति चेत् कालः अपि भावरूपः विषयता प्रतियोगिता अपि भावपदार्थः तर्हि उभयोः भावपदार्थत्वेन ऐक्यं वक्तुं शक्यते किन्तु प्रकृतस्थले आवरणभङ्गः भङ्गः इत्युक्ते नाशः आवरणशक्तेः नाश एव आवरणभङ्गः आवरणभङ्गः अभावपदार्थः एवञ्च कालः भावपदार्थः भावाभावयोः कदापि ऐक्यं न भवति तथा प्रतीतिः न वर्तते भावाभावयोः ऐक्यं नास्ति तस्मात् अत्र यथा नैयायिकैः अतीते घटे ज्ञानविषयताश्रयत्वम् अङ्गीक्रियते तद्वत् अस्माभिः वैयाकरणैरपि अतीते घटे आवरणभङ्ग आश्रयत्वम् आवरणभङ्गाश्रयत्वम् अङ्गीकरिष्यते इति वक्तुं न शक्यते एवं खलु इदानीम् एवं कुतः उच्यते तर्हि भूषणसारे कौण्डभट्टेन नैयायिकानां दृष्टान्तानन्तरं सत्कार्यवादसिद्धान्ताद्वा समाधानद्वयं प्रदत्तं यथा ग्रन्थे पश्यन्तु
यथा नैयायिकैः अतीतेऽपि घटे ज्ञान विषयताश्रयत्वम् अंगीक्रियते तदवत् अस्माभिरपि अतीते घटे आवरण भंग भंगाश्रयत्वम् अंगीकरिष्यते इति एकम्। अथवा सत्कार्यवाद सिद्धान्तः अंगीक्रियते इति समाधानद्वयम् अस्ति खलु। यदि कस्यचित् प्रश्नस्य समाधानद्वयम् भवति चेत् एकं समाधानं परित्यज्य द्वितीयं समाधानम् उच्यते चेत् प्रायः सर्वत्र न कथयामि प्रायः पूर्वसमाधाने अरुचिः भवति। अत्र अरुचिबीजं किं पूर्वसमाधाने अरुचिबीजं किं तर्हि इदम् अरुचिबीजं भवितुम् अर्हति। अतः सत्कार्यवाद सिद्धान्ताद्वा सत्कार्यवाद सिद्धान्त पर्यन्तानुधावनं कोण्डभट्टैः कृतम्। इदानीं कोऽयं सत्कार्यवादः तर्हि उच्यते सदेव सौम्य इदमग्रमासीत् इति श्रुतिः वर्तते। अनया श्रुत्या सर्वस्यापि कार्यस्य सत्यत्वं बोध्यते। तर्हि सत्कार्यं सत् इति यः वदति सः वादः सत्कार्यवादः। तस्य वादस्य अयं सिद्धान्तः वर्तते यत् सर्वमपि कार्यजातम् उत्पत्तेः प्राक् कारणे स्थितं भवति सूक्ष्मरूपेण। कार्यस्य उत्पत्तेः प्राक् स्वकारणे सूक्ष्मरूपेण अवस्थानं भवति। यदा कारणव्यापाराः भवन्ति तदा कारणे विद्यमानं सूक्ष्मरूपेण कार्यं अभिव्यक्तं भवति कारणव्यापारेण। तर्हि कारणव्यापारेण कार्यस्य अभिव्यक्तिः भवति। एवञ्च यदा घटः नष्टः तदानीमपि घटः नष्टः इत्युक्ते घटस्य अव्यक्तिभावः जातः। तर्हि घटः स्वकारणे सूक्ष्मरूपेण वर्तते एव। तर्हि इदानीम् आवरणभङ्गाश्रयत्वं व्यक्ते घटे नास्ति इति वैयाकरणः अपि स्वीकरोति किन्तु स्वकारणे मृदि सूक्ष्मरूपेण अवस्थिते घटे आवरणभङ्गाश्रयत्वं वक्तुं शक्यते। तस्मात् सत्कार्य अनागते घटे इदानीं यस्य घटस्य उत्पत्तिः भविष्यत्काले जायमाना वर्तते तर्हि उत्पत्तेः प्रागपि स्वकारणे घट मृदि घटः सूक्ष्मरूपेण विद्यमानः वर्तते। तस्मात् इदानीम् अनागते घटेपि अनागतः घटः अपि सूक्ष्मरूपेण स्वकारणे अवस्थितः वर्तत एव। तस्मात् अनागते घटे सूक्ष्मरूपेण स्वकारणे विद्यमाने अनागते घटे सूक्ष्मरूपेण स्वकारणे विद्यमाने अतीते घटे आवरणभङ्गाश्रयत्वम् अस्ति। इदानीम् आश्रयः लब्धः अतः आश्रयाभावेऽपि यदि कस्यचित् पदार्थस्य सत्त्वं तत्र बोध्यते तदा पूर्वं नष्टेऽपि घटे घटः जलवान् इति प्रयोगस्य आपत्तिः आसीत्। इदानीं तु आश्रयः अधिष्ठानं लब्धम् अतः तस्य प्रयोगस्य आपत्तिः अपि बाधिता भवति। सत्कार्यवादसिद्धान्तः यदि स्वीक्रियते तदा नष्टः नश्यति नङ्क्ष्यति इत्यादि व्यवहारः कथं भवति। घटः नष्टः घटः जायते घटः नङ्क्ष्यति इत्यादि व्यवहाराः कथं भवन्ति। व्यवहार तर्हि व्यवहार
नियामकत्वं एकया कारिकया बोध्यते तिरोभावाभ्युपगमे भावानां सैव नास्तिता लब्धक्रमे तिरोभावे नश्यतीति व्यपदिश्यते अस्तु नश्यतीति प्रतीयते व्यपदेश इत्युक्ते व्यवहार घटः नष्टः अयं व्यवहारः कदा भवति घटः नश्यति अयं व्यवहारः कदा भवति घटः जायते अयं व्यवहारः कदा भवति तर्हि उच्यते तिरोभावाभ्युपगमे तिरोभावः इत्युक्ते घटस्य अव्यक्तिभावः घटस्य नाशः एव घटस्य तिरोभावः स्वकारणे घटस्य सूक्ष्मरूपेण अवस्थानमेव घटस्य तिरोभावः तर्हि तिरोभावाभ्युपगमे भावानां जन्यपदार्थानां सैव नास्तिता तर्हि यदा कोऽपि पदार्थः सूक्ष्मरूपेण स्वकारणे अवस्थितो भवति तर्हि तस्य पदार्थस्य कृते सः पदार्थः नष्टः इति व्यपदेशः व्यवहारः भवति लब्धक्रमे तिरोभावे लब्धः क्रमः येन उपविशन्तु आगच्छतु लब्धक्रमे तिरोभावे इत्युक्ते लब्धः क्रमः येन असौ लब्धक्रमः लब्धक्रमे तिरोभावे तर्हि इदानीं तिरोभावस्य क्रमः यदा लब्धः भवति क्रमः लब्धः इत्युक्ते कः आशयः येन क्रमेण पदार्थानाम् उत्पत्तिः भवति तेनैव क्रमेण तद्विपरीतक्रमेण तस्य पदार्थस्य नाशः कः सिद्धान्तः येन क्रमेण कस्यचित् पदार्थस्य उत्पत्तिः विपरीतक्रमेण तस्य नाशः अत्र पश्यन्तु यदि अनेन क्रमेण उत्पत्ति भवति प्रथमः क्रमः द्वितीयः क्रमः तृतीयः क्रमः चतुर्थः क्रमः पञ्चमः क्रमः तर्हि नाशः पूर्वम् अस्य भविष्यति तदनन्तरम् अस्य तदनन्तरम् अस्य तदनन्तरम् अस्य एवं क्रमेण नाशः यथा घटस्य उत्पत्तेः क्रमः कः अस्ति पूर्वं परमाणुद्वयसंयोगः तदनन्तरं परमाणुद्वयसंयोगः तदनन्तरं द्वयणुकस्य उत्पत्तिः द्वयणुकसंयोगेन त्रयणुकस्य उत्पत्तिः तदनन्तरं कपालिकायाः उत्पत्तिः पुनः कपालस्य उत्पत्तिः कपालद्वयसंयोगस्य उत्पत्तिः तदनन्तरं घटः जायते इति क्रमः अस्ति खलु घटस्य नाशः कदा भवति घटस्य नाशः इत्युक्ते पूर्वं कपालद्वय घटस्य उत्पत्तेः पूर्वं कारणं किम् आसीत् कपालद्वयसंयोगः तर्हि घटस्य नाशः तद्विपरीतक्रमेण वक्तव्यः खलु येन क्रमेण घटस्य उत्पत्तिः जाता वर्तते तद्विपरीतक्रमेण घटस्य नाशः वक्तव्यः तर्हि अत्र घटः उत्पन्नः ततः पूर्वं तस्य कारणं किम् अस्ति तर्हि पूर्वं कपालद्वयसंयोगः एवं खलु कपालद्वयसंयोगस्य नाशः कपालद्वयसंयोगस्य नाशेन घटस्य नाशः भवति एतावत्पर्यन्तं घटस्य सम्पूर्णतया नाशः न जातः वर्तते कपालद्वयसंयोगस्य नाशानन्तरं कपालिकायाः नाशः तदनन्तरं चतस्रेणोः नाशः तदनन्तरं द्वयणुकस्य नाशः तदनन्तरं परमाणुद्वयसंयोगस्य नाशः यदा परमाणुद्वयसंयोगस्य नाशः भवति तदानीं घटः नष्टः इति प्रतीतिः किन्तु कपालद्वयसंयोगाद् आरभ्य यावत्पर्यन्तं परमाणुद्वयसंयोगस्य नाशः न भवति तावत्पर्यन्तम्
इदानीं नासजनक सामग्रेहे व्यापारः जायमानः वर्तते तरी लब्धक्रमे तिरोभावे इदानीं तिरोभावः जातः न वर्तते तिरोभावस्य क्रमः प्राप्तः वर्तते तदानीं घटः नश्यति इति व्यवहारः भवति एवं खलु तिरोभावाभ्युपगमे भावानां सैव नास्तिता लब्धक्रमे तिरोभावे नश्यतीति प्रतीयते प्रतीयते इत्युक्ते एतादृशी प्रतीतिः प्रामाणिकी वर्तते घटः नश्यति इति प्रतीतिः कदा भवति यदा तिरोभावजनकसामग्र्याः व्यापारः जायमानः भवति तदा घटः नश्यति इति प्रतीतिः भवति साक्षात् अस्माभिः दृश्यते मुद्गर प्रहारेण घटः नष्टः किन्तु सा प्रक्रिया सूक्ष्मा वर्तते साक्षात् घटस्य नाशः न भवति पूर्वं कपालद्वय संयोगस्य नाशः तदनन्तरं कपालिकायाः कपालिका संयोगस्य त्रस्रेणोः परमाणुद्वय संयोग पर्यन्तम् आगन्तव्यम् यदा परमाणुद्वय संयोगस्य नाशः भवति तदा घटः नष्टः इदानीं कपालद्वय संयोगस्य नाशः जातः त्रस्रेणोः परमाणुद्वय संयोगस्य वा नाशः न जातः वर्तते तदानीं घटः नश्यति इति व्यवहारः यदा परमाणुद्वय संयोगस्यापि नाशः जातः घटः स्वकारणे परमाणौ सूक्ष्मरूपेण अवस्थितः वर्तते तदा घटः नष्टः इति प्रतीतिः भवति यदा कारणघटजनककारणव्यापारः भवति तदा घटः जायते इति प्रतीतिः यदा घटजनककारणव्यापारः जायमानः भवति तदा घटः जायते घटः उत्पद्यते घटजनककारणस्य व्यापारः यदा अतीतो भवति समाप्तः तदा घटो जातः इति प्रतीतिः भवति यदा घटजनककारणव्यापारस्य प्रागभावः वर्तते अर्थात् कारणव्यापारः भविष्यति इति प्रतीतिसाक्षिकः प्रागभावः वर्तते तदा घटः भविष्यति घटः जनिष्यते इति प्रयोगः भवति सत्कार्यवादे एवं खलु तर्हि तिरोभावाभ्युपगमे भावानां सैव नास्तिता लब्धक्रमे तिरोभावे नश्यतीति व्यपदिश्यते अथवा नश्यतीति प्रतीयते इयं कारिका आगता एतावत् पर्यन्तं कर्मलक्षणं बोधितं एवञ्च फलाश्रयत्वेन तस्य पदार्थः अत्यन्ताभावः कथं तर्हि सत्कार्यवादे किं किम् इत्युक्ते प्रागभावस्य व्यवस्था भवितुम् अर्हति प्रध्वंसाभावस्य व्यवस्था सम्भवति अत्यन्ताभावस्य व्यवस्था कथम् आचार्यः अत्यन्ताभावः नित्यः वर्तते खलु सत्यं तर्हि इदानीं कार्यं नास्ति कार्यम् इत्युक्ते प्रागभावप्रतियोगित्वमेव कार्यत्वम् अथवा प्रागभावप्रतियोगित्वमेव इदानीम् अत्यन्ताभावस्य प्रागभावः नास्ति अत्यन्ताभावः इत्युक्ते त्रैकालिक घटः नष्टः घटः भविष्यति घटः नास्ति इति प्रतीतिः कथम् एवम् इदानीं घटः नास्ति इत्युक्ते यदि घटः नास्ति इत्यनया प्रतीत्या घटस्य त्रैकालिकसंसर्गावच्छिन्नप्रतियोगिताकाभावः उच्यते तदा त्रैकालिकसंसर्गावच्छिन्नप्रतियोगिताकाभावः इत्युक्ते अत्यन्ताभावः सत्कार्यवादे जन्यपदार्थस्य कृते अत्यन्ताभावः नास्ति सत्कार्यवादे यः पदार्थः उत्पद्यते तस्य कृते एव सत्कार्यवादः यः नित्यपदार्थः अस्ति तस्य उत्पत्तिः असत्कार्यवादिभिः नैयायिकैः अपि न स्वीक्रियते खलु इदानीं नैयायिकानां नये आकाशं नित्यं वर्तते एवं खलु
तरी इदानीम आकाशम यदि नित्यमस्ति तरी नित्यस्य अत्यंताभावः स्वीक्रियते वा न स्वीक्रियते तदवत् सत्कार्यवादः कस्य कृते अस्ति कार्यं सत् इदानीं यदि अत्यंताभावः कार्यपक्षौ प्रविष्टो न भवति तस्य नित्यत्व इत्युक्ते अत्यंताभावः तेषां मते तर्हि नास्ति घटात्यंताभावः वक्तुं न शक्यते घटात्यंताभावः इत्युक्ते यदि घटात्यंताभावः प्रतीति साक्षिकः उच्यते चेत् घटपदेन सूक्ष्म घटः न विवक्षितः अपितु स्थूल घटः विवक्षितः स्थूल घटस्य अत्यंताभावः अस्ति इति वक्तव्यम् इदानीम् आचार्यः अयं प्रश्नः बौद्धार्थवादेपि भवितुम् अर्हति खलु इदानीं ये बौद्धार्थं स्वीकुर्वन्ति तेषां नये घटात्यन्ताभावः कथम् अस्ति अस्माभिः उच्यते घटात्यन्ताभावः अनेन अभावेन यस्य प्रतियोगिनः अवगाहनं भवति स घटः प्रतियोगी बाह्य घटः वर्तते इति सत्कार्यवादे भी उच्यते सः घटः व्यक्तघटः अनया प्रतित्या अहमेन अभावेन प्रतियोगितया यस्य घटस्य अवगाहनं भवति सः घटः व्यक्तघटः वर्तते स्थूलघटस्य स्थूलघटस्य प्रतियोगितया अवगाहनम् अनेन अभावेन भवति सूक्ष्मघटस्य न सूक्ष्मघटस्तु नित्यः वर्तते इत्युक्ते व्यक्तघटः नास्ति नास्ति इत्यर्थः यथा बौद्धार्थवादे बाह्यघटः नास्ति इति उच्यते खलु तद्वत् व्यक्तघटः नास्ति एवं रीत्या घटो नास्ति इत्यादि व्यवहाराणां प्रतीतिः सम्पादनीया किं किं तद् उक्तं खलु घटः नङ्क्ष्यति इत्युक्ते यदा घटनाशजनककारणव्यापारस्य प्रागभावः घटनाशजनकं यत् कारणं तस्य व्यापारः भविष्यति इति स्थितिः वर्तते तदा घटः नङ्क्ष्यति इति प्रयोगः घटः नष्टः यदा सः कारणव्यापारः अतीतः समाप्तः तदा घटः नष्टः कारणव्यापारस्य प्रागभावः यदा वर्तते तदा घटः नङ्क्ष्यति इति प्रतीतिः तर्हि एतावत्पर्यन्तं कर्मलक्षणम् उक्त्वा फलास्त्रयत्वेन कर्मसंज्ञाञ्च विधाय सर्वत्र समन्वयः दर्शितः इतः पर्यन्तं इतः अग्रे कर्म लक्षणं पुनः परिष्कर्तुं कांचन प्रश्नान् उपस्थाप्य तस्य समाधानं ददते ग्रंथकाराः इदानीं कर्मलक्षणं किं जातं क्रियाजन्य फलाश्रयः कर्म अर्थात् क्रियाजन्य फलाश्रयत्वं कर्मत्वं एवं लक्षणे उच्यमाने चैत्रः गच्छति इति वाक्ये चैत्रः ग्रामं गच्छति इति वाक्ये क्रिया उत्तरदेश संयोगानुकूल व्यापारात्मिका क्रिया तज्जन्यं फलं संयोगः तदाश्रयः यथा ग्रामः वर्तते तदवत् चैत्रः अपि वर्तते संयोगस्य दुष्टत्वा एवं खलु तर्हि यथा चैत्रः ग्रामं गच्छति इति प्रयोगः तदवत् चैत्रः चैत्रं गच्छति इति प्रयोगस्य चैत्रः चैत्रं ग्रामं च गच्छति अथवा चैत्रः गच्छति इत्यस्य स्थाने चैत्रः चैत्रं गच्छति इति प्रयोगस्य आपत्तिस्या एवमेव प्रयागात् गच्छति चैत्र प्रयागात् काशीं गच्छति चैत्रे गच्छति इति सप्तम्यन्तं पदं प्रयागात् काशीं गच्छति चैत्रे प्रयागस्यापि कर्मत्वापत्तिः कुतः अत्र गच्छति इत्यत्र गमधात्वर्थः
उत्तर देश संजोगानुकूलो व्यापार अनेन व्यापारेण यथा संजोगः जन्यते तदवत् विभागोपि जन्यते एवं खलु। तर्हि क्रिया इत्युक्ते तादृश संजोगानुकूल व्यापारात्मिका क्रिया जन्यं यथा तज्जन्यः यथा संजोगः वर्तते तदवत् विभागोपि अस्ति संजोगास्त्रयत्वेन यथा काश्याः कर्मसंज्ञा तदवत् प्रयागस्यापि कर्मसंज्ञा स्यात् एवञ्च प्रयागात् काशीं गच्छति चैत्रे प्रयागं काशीं गच्छति इति प्रयोगापत्ति स्यात् एवं खलु। वस्तुतः इति ग्रंथ योजना जाता खलु अत्र प्रयागात् काशीं गच्छति अस्मिन् प्रयोगे प्रयागं काशीं गच्छति इति प्रयोगस्य आपत्तिः दत्ता। वस्तुतः विभागस्य फलत्वमेव न संभवति कुतः फल लक्षणं किमस्ति फल लक्षणं वर्तते तद्धात्वर्थ जन्यत्वे सति तद्धात्वर्थनिष्ठ प्रकारता निरूपित तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारता श्रयत्वे सति तद्धात्वर्थत्वम् एवं खलु। इदानीं विभागे तद्धात्वर्थ जन्यत्वम् अस्ति तद्धात्वर्थ व्यापारनिष्ठ विशेष्यता निरूपित प्रकारता आश्रयत्वमपि वर्तते अस्ति न वा न अवगत नहीं समझे प्रयागात् काशीं गच्छति इति वाक्यमस्ति खलु। इदानीं गमधात्वर्थ व्यापारनिष्ठ विशेष्यता निरूपित प्रकारताश्रयत्वं विभागे वक्तव्यमस्ति कथं भवति यतो हि सर्वाण्यपि कारकाणि क्रियायां विशेषणानि भवन्ति खलु। तर्हि प्रयागा प्रयागः अपादान कारणं वर्तते खलु अपादान कारकम् अस्ति खलु। तर्हि अपादान कारकमपि कुत्र विशेषणम् उत्तरदेश संजोगानुकूल व्यापारात्मिकायां क्रियायां विशेषणं वर्तते अपादान कारकम् एवं खलु। अपादानम् इत्युक्ते विभागाश्रयः यदि विभागाश्रयः प्रकारः वर्तते व्यापारे चेत् विभागोपि प्रकारः वर्तते। यदि क्वचित् घटः प्रकारतया कस्मिंश्चित् पदार्थे अन्वेति चेत् घटत्वमपि प्रकारतया तस्मिन् पदार्थे अन्वेत्येव यथा घटाभावः। अत्र घटाभावः इत्युक्ते अभावे घटः प्रकारतया अन्वेति न वा तर्हि घटत्वमपि प्रकारतया अन्वेति न वा प्रतियोग विशेषिता भावः विशिष्ट वैशिष्ट्यावगाहि धर्म मर्यादां नातिशेते। प्रतियोग विशेषिता भावः विशिष्ट वैशिष्ट्यावगाहि धर्म मर्यादां नातिशेते इति व्युत्पत्तिवादे गदाधर भट्टाचार्यः वदति। अर्थात् अभावे प्रतियोग विशेषिता भावः प्रतियोगिना विशेषितः अभावः यदि अभावे प्रतियोगिनः प्रकारतया अन्वयः भवति तदा सः अभावः प्रतियोगी विशेषितः अभावः कथ्यते। प्रतियोगी विशेषिताभावः विशिष्ट वैशिष्ट्यावगाहि बोधमर्यादा नातिशेते अर्थात् घटस्य यदि अन्वयः अभावे वर्तते चेत् घटत्वस्यापि अभावे अन्वयः भवत्येव। घटस्य
अभावे अन्वय प्रतियोगिता निरूपकत्व संबंधेन घटत्वस्य तु स्वाश्रय प्रतियोगिता निरूपकत्व संबंधेन स्वं घटत्वं तदाश्रयः घटः तन्निष्ठाया प्रतियोगिता तन्निरूपकत्वं अभावे वर्तते चेत् इदानीं प्रतियोगि विशेषिताभावः विशिष्ट वैशिष्ट्यावगाहि धर्ममर्यादां नातिशेते इति अभावस्थले भावस्थलेपि तथा वक्तुं शक्यते यथा घटवत् भूतलम् यदि घट विशेषितं भूतलम् अस्ति चेत् घटत्व विशेषितमपि भूतलम् वर्तत एव एवं खलु घटस्य भूतले संयोग सम्बन्धेन इदानीं घटत्वस्य स्वाश्रय संयोग सम्बन्धेन भूतले विशेषणत्वम् अस्ति एवं खलु तर्हि प्रयागः अपादान कारणं कारकम् अपादानं च विभागाश्रयः यदि विभागाश्रयः संयोगानुकूल व्यापार रूपायां क्रियायां विशेषणं वर्तते चेत् विभागः अपि विशेषणम् अस्ति न वा अस्ति खलु तर्हि उत्तरदेश संयोगानुकूल व्यापार अनिष्ठ विशेष्यता निरूपित प्रकारकाश्रयत्वं विभागे अस्ति न वा अस्ति किन्तु तद्धात्वर्थत्वं न वर्तते विभागे गम धात्वर्थत्वं नास्ति अतः गम धात्वर्थत्वाभावात् विभागस्य फलत्वमेव न संभवति चेत् फलाश्रयत्वस्य कर्मसंज्ञायाः आपादनं कुतः किन्तु इदं विशेषणं किमर्थं दत्तं तत् कुत्र धात्वर्थनिष्ठ विशेषता निरूपित प्रकारताश्रयत्वं इति विशेषणस्य किं फलम् इदानीं धात्वर्थ व्यापार जन्यत्वे सति तद्धातु वाच्यत्वं फलत्वम् एवम् एवं तथा यदि उच्यते तर्हि इदानीं फललक्षणस्य विभागे अतिव्याप्तिः स्यात् खलु तद्धात्वर्थत्वं नास्ति न न इदानीं तद् फललक्षणं तु धात्वर्थप्रकरणे एव फललक्षणं वक्तव्यं खलु तत्र फललक्षणं किम् उच्यते अत्र तु केवलं फलाश्रयत्वेन कर्मसंज्ञा वक्तव्या तथा फललक्षणं वक्तव्यं येन चैत्रागच्छति इत्यादौ विभागस्य व्यावृत्तिः स्यात् तथा किमपि फललक्षणम् उच्यत तल्लक्षणं किम् तद्धात्वर्थजन्यत्वे सति तद्धातु वाच्यत्वं तर्हि तद्धातु वाच्यत्वं विभागे नास्ति अतः न तस्य फलत्वं तर्हि प्रयागस्य कर्मत्वापत्ति एव नास्ति नास्ति प्रयागात् गच्छति चैत्रे विशेषणं यद्दत्तं तत् फललक्षणे भवद्भिः तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारताश्रयत्वं अस्य दलस्य फललक्षणे तु आवश्यकता नास्ति न फल इदानीं विभाग व्यावृत्त्यर्थं यत्किमपि फललक्ष विभाग देवदत्तः ग्रामं गच्छति इत्यादौ विभागस्य तु फलत्वं नेष्यते यदि यत्किमपि लक्षणं भवतु यदि तादृशं लक्षणम् उच्यते चेत् प्रयागस्य कर्मत्वापत्तिः न भवति सत्यम् यदि तद्धात्वर्थ जन्यत्वे सति तद्धात्वर्थत्वम् एतावदेव उच्यते तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारताश्रयत्वम् इदानीं पतधात्वर्थः विभागजन्यसंयोगः अस्ति खलु इदानीं तद्धात्वर्थत्वमपि अस्ति तद्धात्वर्थजन्यत्वमपि अस्ति किन्तु तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारताश्रयत्वं न वर्तते विभागजन्यसंयोगः पतधात्वर्थः इदानीं संयोगे आचार्य न यदि तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारताश्रयत्वं न दीयेत तथा सति पतधात्वर्थ विभागजन्य संयोगे अतिव्याप्तिः फललक्षणस्य कुतः संयोगे तद्धात्वर्थ जन्यत्वम् अस्ति न वा तत् तावत् लक्षणं नोक्तं तद्धात्वर्थ व्यापार जन्यत्वे सति तद्धातु वाच्यत्वम् इदं लक्षणम् अस्ति
इदानीं विभागस्य व्यापार रूपता भवतु फलस्यापि क्वचित् व्यापार रूपताङ्गी क्रियते खलु तर्हि व्यापारस्य लक्षणं विभागे गच्छति वा कुत्र धातुवाच्य विभाग व्यापारस्य लक्षणं तद् विभागे अस्ति वा इदानीं पतधातुत्वर्थः विभागजन्य संयोगः वर्तते स्थ संयोगः किम् स्थानापन्नः संयोगः एव व्यापारस्थानापन्नः तद् विभागोऽपि व्यापारस्थानापन्नः भवतु संयोगे व्यापारस्य लक्षणं गच्छति इदानीं विभागे कुतः न व्यापारस्य लक्षणं यतोहि तद्धात्वर्थ फलजनकत्वे सति तद्धातुवाच्यं इदानीं मया किं लक्षणं किम् उक्तं तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारता तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारता श्रेयत्वे सति तद्धात्वर्थत्वम् इदं लक्षणम् उक्तम् तत्र भवद्भिः द्वितीय सम्बन्धस्य व्यावर्त्यं पृष्टं खलु अस्मिन् लक्षणे इदानीं व्यापारपदं नास्ति तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारताश्रयत्वे सति तद्धात्वर्थत्वम् एवं खलु इदानीं यदि द्वितीयः सम्बन्धः न दीयते तथा सति विभागजन्य संयोगे अतिव्याप्तिः व्यापार पदं न दीयते चेत् किं किं व्यापार पदम् अत्र लक्षणे नास्ति खलु यदि यदि एतत् सम्बन्धं विहाय तत्रैव व्यापार पदं योज्यत तद्धात्वर्थ व्यापार जन्यत्वे सति तद्धात्वर्थत्वम् एवं यदि योज्यते तावतापि संयोगे अतिव्याप्तिः सम्भवत्येव यतो हि यथा संयोगस्य व्यापारपदग्राह्यत्वं वर्तते तद्वत् विभागस्यापि व्यापारपदग्राह्यत्वं भवत्येव संयोगः यदि व्यापारस्थानापन्नः तर्हि विभागः कुतो न व्यापारस्थानापन्नः भवितुम् अर्हति क्षणं विभागे गच्छति वा इदानीं कीदृशं लक्षणं क्रियते यत् संयोगे गच्छति इत्युक्ते किं लक्षणमस्ति तत्र भूषणसारे यदि एतादृशं लक्षणं क्रियते आचार्यः तद्धात्वर्थत्वे सति तद्धात्वर्थनिष्ठ प्रकारतानिरूपित विशेष्यताश्रयत्वे विशेष्यताश्रयत्वं व्यापारत्वम् अथवा मूलरीत्या व्यापारस्तु साध्यत्वेनाविधीयमाना क्रिया तर्हि यथा विभागजन्यसंयोगः साध्यत्वप्रकारकप्रतीतिविषयः भवति तद्वत् विभागोऽपि साध्यत्वप्रकारकप्रतीतिविषयः अस्ति एव विक्लित्यनुकूलव्यापारः इत्यत्र यथा व्यापारस्य साध्यत्वेन प्रतीतिः तद्वत् विक्लितेः अपि साध्यत्वेन प्रतीतिः अस्ति एव तर्हि यदि अत्र द्वितीयसम्बन्धस्य स्थाने प्रथमसम्बन्धे तद्धात्वर्थजन्यत्वम् इत्यत्र यदि व्यापारपदं निवेश्यते तद्धात्वर्थव्यापारजन्यत्वं तावतापि विभागजन्यसंयोगे अतिव्याप्तिः स्यादेव तद्दोषवारणाय इदानीं तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारताश्रयत्वम् इदानीं तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारताश्रयत्वं संयोगेन वर्तते अपि तु विभाग तद्धात्वर्थ विभागनिष्ठ प्रकारता निरूपित विशेष्यताश्रयत्वम् अस्ति इति कृत्वा अतिव्याप्तेः वारणं भवति इदानीं भवतु कुत्र न इदानीं तद्धात्वर्थनिष्ठ प्रकारतानिरूपित विशेष्यताश्रयत्वमस्ति इदानीं वृक्षात् पतति वृक्षात् पर्णं पतति अस्मिन् अस्मात् वाक्यात् व्यापारमुख्यविशेष्यक शाब्दबोधः भवद्भिः उत्पादनीयः खलु तर्हि पतधात्वर्थसंयोगमुख्यविशेष्यक एव शाब्दबोधः आपादनीयः यदि संयोगाश्रयत्वं भूम उच्यते चेत् व्यापारमुख्यविशेष्यक शाब्दबोधः न भवति खलु अयम् आशयः न गृहीतः इदानीं वृक्षात् पर्णं पतति अस्ति खलु
अस्मात् वाक्यात् कीदृशः शब्दबोधः वृक्षावधिक पर्णकर्त्रिक विभागजन्य संयोगः अयमेव शब्दबोधः खलु अस्मिन् शब्दबोधे संयोगे प्रकारपाश्रयत्वमस्ति यतो हि कर्त लभ्यानान्नये प्राचीनानान्नये वा कर्तृप्रत्यय समभिव्यहारे व्यापार मुख्य विशेष्यक एव शब्दबोधः स्वीकर्तव्यः खलु तर्हि अत्र व्यापार स्थानापन्नः वर्तते संयोगः तन्मुख्य विशेष्यक एव शब्दबोधः तर्हि संयोगे पतधात्वर्थ संयोगे कदापि प्रकारताश्रयत्वं वक्तुं न शक्यते यदि उच्यते चेत् भवतां सिद्धान्तहानिः सिद्धान्तः व्याकुप्येत यतो हि कर्तृप्रत्यय समभिव्यहारे कर्म प्रत्यय समभिव्यहारे च व्यापार मुख्य विशेष्यक एव शब्दबोधः भवद्भिः अंगीकृतः वर्तते इदानीं संयोगस्य प्रकारतया भानं यदि शब्दबोधे उच्यते चेत् इदानीं संयोग मुख्य विशेष्यकः शब्दबोधः न स्यात् तस्मात् पपधातु घटित वाक्यात् कदापि संयोग प्रकारकः शब्दबोधः आपादयितुं न शक्यते वैयाकरणे अतः इदानीं अतिव्याप्तेः वारणं भवति अस्याम् स्थितौ प्रयागस्य तु कर्मत्वं न संभवति तर्हि कुतः दोषः दत्तः एवं खलु तदा उच्यते भवद्भिः यत् आपादनं क्रियते तद् आपादनं ग्रन्थकारस्यापि अभिमतं वर्तते भूषणकारस्यापि अयं दोषः अभिमतः वर्तते अत एव भूषणे प्रयागस्य तु कर्मत्वं संभावितमपि न इति अग्रे भूषण पक्षति एक दो पेज के बाद में देखिए प्रयागस्य तु कर्मत्व यदा नैयायिकानां खंडनम् आरभ्यते तदानीं प्रयागस्य तु कर्मत्वं संभावितमपि न इत्युक्ते इदानीं विभागस्य धात्वर्थ फलत्वं न संभवति तस्मात् फलाश्रयत्वाभावात् प्रयागस्य कर्मसंज्ञायाः प्राप्तिरेव नास्ति न प्राप्तं विभाग प्रयागस्य कर्मत्वं तु संभावितमपि न प्रयागात् काशीं गच्छति चैत्रे प्रयागस्य कर्मत्वापत्तिः तत्र प्रश्नः स्यात् खलु विभागस्य धात्वर्थफलत्वाभावेन इदानीं फलाश्रयत्वाभावात् प्रयागस्य कर्मसंज्ञा कथं स्यात् इति भवति खलु प्रश्नः तर्हि उच्यते वस्तुतः अयं प्रश्नः वर्तते एव अयं प्रश्नः ग्रन्थकारस्यापि अभिष्ट एव वर्तते अतः प्रयागस्य कर्मसंज्ञायाः प्राप्तिरेव नास्ति इति ग्रन्थकारः अपि मनुते एवं खलु तर्हि अत्र चैत्रः चैत्रं गच्छति इत्यत्र चैत्रस्य कर्मसंज्ञायाः प्राप्तिस्तु वर्तते यतोहि गमधात्वर्थ संयोगः फलं वर्तते तत्र फललक्षणं गच्छति अथ च इदानीं संयोगाश्रयः यथा ग्रामः भवति तद्वत् संयोगाश्रयः चैत्रोऽपि वर्तते तर्हि संयोगाश्रयत्वेन ग्रामस्यैव चैत्रस्यापि कर्मत्वापत्ति स्यात् कर्मत्वापत्तौ कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तौ चैत्रश्चैत्रं गच्छति चैत्रः गच्छति इत्यस्य स्थाने चैत्रश्चैत्रं गच्छति चैत्रः ग्रामं गच्छति इत्यस्य स्थाने चैत्रः चैत्रं ग्रामं च गच्छति इति प्रयोगस्य आपत्ति स्यात् तदुपरि कोण्डभट्टैः उच्यते सत्यम् अत्र कर्मसंज्ञा प्राप्ता वर्तते चैत्रस्य इदानीं चैत्रस्य कर्मसंज्ञापि प्राप्ता एवञ्च व्यापाराश्रयत्वेन चैत्रस्य कर्तृसंज्ञापि प्राप्ता वर्तते कर्मसंज्ञापि प्राप्ता अस्ति कर्तृसंज्ञापि प्राप्ता वर्तते कर्तृसंज्ञा कर्मसंज्ञायाः अप्राप्तियोग्यस्थले अकर्मकधातौ घटः जायते इत्यत्र सावकाशः कर्मसंज्ञा यत्र फलतया संयोगः धात्वर्थः न वर्तते ओदनं पचति इत्यादि तत्र देवदत्तस्य कर्मसंज्ञायाः प्राप्ति नास्ति तर्हि इदानीं कर्तृसंज्ञायाः अप्राप्तियोग्यस्थले ओदनं पचति इत्यत्र कर्मसंज्ञा सावकाशः एवं खलु तर्हि उभयोः संज्ञयोः तदप्राप्तियोग्ये इत्युक्ते परस्परा प्राप्तियोग्यस्थले
सावकाशत्वं वर्तते। इदानीं चैत्र गच्छति अथवा चैत्र ग्रामं गच्छति इत्यत्र चैत्रस्य कर्म संज्ञा अथ च कर्तृ संज्ञा प्राप्ते स्तः तत्र विप्रतिषेधः जातः। विप्रतिषेधः इत्युक्ते अन्यत्र अन्यत्र लब्धावकाशयोः कर्तृकर्म संज्ञयोः एकत्र चैत्रे प्राप्तिः वर्तते। अतः तुल्यबल विरोधः अस्ति, तुल्यबल विरोध एव विप्रतिषेधः, विप्रतिषेधे परं कार्यम्। तस्मात् कर्तुरीप्सिततमं कर्म इति सूत्रं पूर्वं वर्तते, स्वतन्त्रः कर्ता इति सूत्रं अष्टाध्याय्यां परमस्ति। अतः परया कर्तृसंज्ञया कर्मसंज्ञायाः बाधो भवति। कर्मसंज्ञा बाधिता चेत् इदानीं द्वितीयोत्पत्तिः भवितुं नार्हति। तस्मात् चैत्रः गच्छति इत्यस्य स्थाने चैत्रः चैत्रं गच्छति इति प्रयोगस्य आपत्तिः न वर्तते। एवं खलु? एवमेव इदानीं द्वितीयायाः आपत्तिः कुतो न भवति इति नैयायिकानां पक्षतः प्रश्नः। प्रश्नस्य कः आशयः? इदानीं परया कर्तृसंज्ञया कर्मसंज्ञायाः बाधः भवतु, संज्ञायाः बाधः भवतु, पदार्थबाधस्तु कर्तुं न शक्यते। पदार्थः कः? क्रियाजन्यसंयोगाश्रयः चैत्रः, अयं पदार्थः अस्ति। क्रियाजन्यसंयोगाश्रयस्य चैत्रस्य केनचित् शास्त्रेण बाधः कर्तुं न शक्यते खलु, अयं संयोगाश्रयः वर्तते। तर्हि अस्य कर्मसंज्ञा मास्तु, किन्तु संयोगाश्रयः अस्ति न वा? तर्हि क्रियाजन्यफलाश्रयत्वात् चैत्रशब्दात् द्वितीया भवतु इति प्रश्नः। तदा वैयाकरणः समाधत्ते यत् द्वितीयोत्पत्तौ कर्मसंज्ञा एव नियामिका वर्तते, क्रियाजन्यफलाश्रयत्वं द्वितीयोत्पत्तौ नियामकं नास्ति। एवं खलु? द्वितीयोत्पत्तौ कर्मसंज्ञा एव नियामिका वर्तते, क्रियाजन्यफलाश्रयत्वं नियामकं नास्ति। तर्हि उच्यते, भवतां कः अभिप्रायः? यः कर्मसंज्ञकः भवति स एव क्रियाजन्यफलाश्रयः, यः क्रियाजन्यफलाश्रयः भवति स एव कर्मसंज्ञा। ये बोल मोल क्या किए हो भाई? एवं खलु? तेषां पक्षतः अयं प्रश्नः, नैयायिकानां पक्षतः अयं प्रश्नः। भवान् किं वदति? द्वितीयोत्पत्तौ कर्मसंज्ञा एव नियामिका वर्तते, क्रियाजन्यफलाश्रयत्वं नियामकं नास्ति। एवं खलु? अत्र कर्मसंज्ञा तु चैत्रस्य बाधिता कर्तृपरया कर्तृसंज्ञया, अतः चैत्रस्य कर्मसंज्ञा नास्ति, तस्मात् द्वितीया न भविष्यति। तदुपरि नैयायिकानां प्रश्नः, इदानीं क्रियाजन्यफलाश्रयत्वम् अस्ति, कर्मसंज्ञा नास्ति इति कुतः उच्यते? फलाश्रय क्रियाजन्यफलाश्रयत्वम् एव कर्मत्वं वर्तते खलु। तर्हि क्रियाजन्यफलाश्रयत्वम् अस्ति, तस्य कर्मसंज्ञा क्रियतां, करणसंज्ञा क्रियतां, किमपि क्रियतां, किन्तु क्रियाजन्यफलाश्रयत्वस्य बाधस्तु कर्तुं न शक्यते खलु। तर्हि अतः क्रियाजन्यफलाश्रयत्वम् एव द्वितीयायाः उत्पत्तौ नियामकं वर्तते, तच्च वर्तते चैत्रे, तस्मात् चैत्रशब्दात् द्वितीया भवतु। तदा वैयाकरणः वदति यत् सर्वोऽपि क्रियाजन्यफलाश्रयः पदार्थः कर्मसंज्ञकः न भवति, अतः एवं भ्रमः न पालनीयः भवद्भिः यत् क्रियाजन्यफलाश्रयः कर्मसंज्ञक एव भवति इति, एवं भ्रमः न पालनीयः। कर्मपदार्थः भिन्नः, क्रियाजन्यफलाश्रयः भिन्नः, तस्मात् क्रियाजन्यफलाश्रयत्वं द्वितीयायाः उत्पत्तौ न नियामकम्, अपि तु कर्मसंज्ञा एव नियामिका वर्तते। अन्यथा यदि एवं नोच्यते चेत् गमयति कृष्णं गोकुलम्, देवदत्तः कृष्णं गोकुलं गमयति इति वाक्यं वर्तते। कृष्णः गोकुलं गच्छति,
तम देवदत्तः प्रेरयति इति देवदत्तः कृष्णं गोकुलं गमयति। अत्र गमधातोः अर्थः उत्तरदेश संयोगानुकूलो व्यापारः, गमधातोः विहितः णिचः तदनुकूलो व्यापारः अर्थः, एवञ्च उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापारः गमिधात्वर्थः अयन्त गमिधात्वर्थः, एवं खलु। अत्र प्रथम व्यापार जन्य फलाश्रयत्वं गोकुले वर्तते, चरम व्यापार जन्य फलाश्रयत्वं कृष्णे वर्तते, एवं खलु। अतः द्वितीया विभक्ति उभयत्रापि भवति, गोकुल शब्दात् अपि द्वितीया एवञ्च कृष्ण शब्दात् अपि द्वितीया विभक्तिः भवति। यदि क्रियाजन्य फलाश्रयत्वमेव द्वितीयोत्पत्तो नियामकं स्यात् तथा सति कृष्णः देवदत्त कृष्णेन ओदनं पाचयति, अत्र कृष्ण शब्दात् अपि द्वितीया विभक्ति स्यात्। कुतः इति चेत् कृष्णः क्रियाजन्य फलाश्रयस्तु वर्तते किन्तु कर्म संज्ञकः नास्ति। कुतः इति चेत् पाचि धातोः ण्यन्त पाचि धातोः कः अर्थः? विक्लित्य अनुकूल व्यापारानुकूल व्यापारः, ण्यन्त पाचि धातोः अर्थः। इदानीं विक्लित्य अनुकूल चरम व्यापार जन्यं यत् फलं वर्तते तदाश्रयत्वं कृष्णे अस्ति न वा? कृष्णा पचति तं देवदत्तः प्रेरयति इति देवदत्तः कृष्णेन तण्डुलं पाचयति इति प्रयोगः। तर्हि चरम व्यापार जन्य फलाश्रयत्वं कृष्णे अस्ति न वा? फलाश्रयत्वं तु कृष्णे वर्तते, कृष्ण कृष्णस्य कर्मसंज्ञा न भवति। कुतः इति चेत् गतिबुद्धि प्रत्यवशानार्थ शब्द कर्मा कर्मकाणां अणिकर्ता सणौ इति सूत्रं नियमार्थं वर्तते, अस्य सूत्रस्य नियमार्थत्वम् अस्ति। कुतः इति चेत् सूत्रस्य उदाहरणं किं वर्तते? शत्रून गमयत् स्वर्गम् अस्ति खलु। इदानीं पत्रोः कर्मसंज्ञा विधानार्थम् इदं सूत्रम् आरब्धं खलु। इदानीं शत्रोः कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव सिद्धा वर्तते। कथम्? क्रिया इदानीं गमधातोः अर्थः कः? उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापारः, चरम व्यापार जन्य फलं वर्तते प्रथमः व्यापारः, तदाश्रयत्वं शत्रुः अस्ति न वा? अतः गतिबुद्धि प्रत्यवशानार्थ शब्द कर्मा कर्मकाणाम् अणिकर्ता सणौ अनेन सूत्रेण अण्यन्तावस्थायाः कर्तुः ण्यन्तावस्थायां कर्मसंज्ञा विधीयते, किन्तु अण्यन्तावस्थायाः कर्तुः ण्यन्तावस्थायां कर्मसंज्ञा तु कर्तुरीप्सिततमं कर्म इति सूत्रेणैव सिद्धा वर्तते। अतः सिद्धे सति आरभमाणो विधिः नियमाय कल्प्यते, तथा च गतिबुद्धि प्रत्यवशानार्थ शब्द कर्मा कर्मकाणाम् अणिकर्ता सणौ अदः सूत्रं नियमार्थं भवति। ण्यन्तस्थले यदि चरम फलाश्रयस्य चरम व्यापार जन्य फलाश्रयस्य कर्म संज्ञा स्यात् तर्हि गम गत तर्हि गम प्रकृतिक ण्यन्त धातूपस्थाप्य चरम व्यापार जन्य फलाश्रयस्यैव ण्यन्तावस्थायां कर्मसंज्ञा एवं न न इदानीं गतिबुद्धि इति सूत्रेण कस्य कर्मसंज्ञा
शत्रो एवं खलु इदानीं शत्रोः कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव सिद्धा तत्र ईप्सिततमत्वं यत्किञ्चित् धातुपात्त प्रधानीभूत व्यापारजन्य फलाश्रयत् खलु तर्हि अत्र यत्किञ्चित् धातु इत्यनेन गमधातुः गृह्यते गमधातुपात्त प्रधानीभूतः व्यापारः चर्मः व्यापारः तज्जन्यं फलं व्यापार रूपं फलं तदाश्रयत्वं शत्रौ अस्ति न वा न अवगतम् सैकद्जी चिंता न करणीय अस्ति न वा जबरदस्ती मत बोलिए गुरुजी परेशान होंगे इसलिए जो है जबरदस्ती नहीं अस्ति तरी इदानीं शत्रोः कर्म से आज सब लोग धीरे धीरे जा रहे हैं क्या बात है ओहो तरी शत्रोः कर्म संज्ञा विधानार्थ गतिबुद्धि प्रत्यवशानार्थ शब्द कर्मा कर्मकाणाम अणिकर्ता सणो इति सूत्रस्य आरंभः आसीत् खलु इदानीं तस्य कर्म संज्ञा तु कर्तुरीप्सित कर्म इति सूत्रैव सिद्धा वर्तते अतः गतिबुद्धि इति सूत्रं नियमार्थं भवति किं नियमं करोति अर्यन्तावस्थायाम् अर्यन्तावस्थायाः कर्तुः कर्मसंज्ञा स्यात् तर्हि गतिबुद्धि इति सूत्रोपात्त धातूनां योगे एव एवं खलु तर्हि देवदत्तः कृष्णेन ओदनं पाचयति अत्र पच धातुः गतिबुद्धि इति सूत्रे उपातः न वर्तते अतः पच धातु योगे कृष्णस्य कर्म संज्ञा न भवति क्रियाजन्य फलाश्रयत्वम् अस्ति न वा अस्ति तर्हि कृष्णे क्रियाजन्य फलाश्रयत्वं वर्तते किन्तु कृष्णस्य कर्म संज्ञा नास्ति अतः कर्म संज्ञकत्वं अथ च क्रियाजन्य फलाश्रयत्वं एकमेव इति वक्तुं न शक्यते कर्म संज्ञकत्वं तु कृष्णे नास्ति किन्तु क्रियाजन्य फलाश्रयत्वं वर्तते यदि द्वितीयोत्पत्तौ क्रियाजन्य फलाश्रयत्वं एव नियामकं स्यात् तर्हि क्रियाजन्य फलाश्रयत्वस्य कृष्णे सत्वा यथा गोकुलं कृष्णं गमयति इत्यादौ कृष्ण शब्दात् द्वितीया भवति तदवत् देवदत्तः कृष्ण पाचयति इत्यत्रापि कृष्ण शब्दात् द्वितीयायाः आपत्तिः स्यात् एवं खलु अतः क्रियाजन्य फलाश्रयत्वं द्वितीयोत्पत्तौ न नियामकं तस्मात् अत्र द्वितीयायाः आपादनं कर्तुं न शक्यते अवगतं तर्हि उच्यते अस्तु कर्मसंज्ञायाः परत्वाद् बाधः कृतः कर्मकत्वापत्तिरपि अस्ति खलु तर्हि संयोगः फलम् अधुना व्यापारोपि चैत्रे अस्ति संयोगोपि व्यापारे अस्ति संयोगस्य दिष्टत्वात् अधुना फलसमानाधिकरणे व्यापारवाचकत्वम् आगतम् इति तदा धात्वर्थप्रकरणं स्मर्यते खलु किञ्चित् स्मर्यते अहं स्मारयामि फलव्यापारयोरेकनिष्ठतायाम् अकर्मकः धातुस्तु तयोः धर्मिभेदे सकर्मक उदाहृतः यम कारिका अस्ति खलु अस्याः कारिकायाः मूले एव अकर्मकत्वं नाम फल समानाधिकरण व्यापार वाचकत्वम् अस्ति खलु तर्हि
फल व्यापार यो हो एक निष्ठताया एक मात्र निष्ठताया इत्यर्थः तेना गच्छति इत्यादौ गम धातो न अकर्मकत्वापत्ति ही मूले अस्ति। देख लीजिए एक बार, एक निष्ठतायाम इत्यस्य एक मात्र निष्ठतायाम तेन गमयति इत्यादौ गम धातोः न अकर्मकत्वापत्ति ही नहीं मिला। एक के हो जाएगा एवं खलु अस्तु केवलम भवतः स्मारयामि अन्यथा निचिन्तनीयम् यत् अस्य प्रश्नस्य समाधानं पूर्वं दत्तं वर्तते मूलग्रन्थे एव इति कृत्वा सः ग्रन्थः अपि भवतां बुद्धौ स्थितः स्यात् एतदर्थम् अहं तथा वदामि अन्यथा किमपि न चिन्तनीयम्। तर्हि हा कर्तृसंज्ञा कर्मसंज्ञायाः बाधा भवति उक्तं चैत्रश्चैत्रं गच्छति अत्र उभयोः संज्ञयोः प्रसङ्गः कथं सम्भवति। इदानीं कर्तृसंज्ञा कस्य भवति धातुपात प्रधानीभूत व्यापाराश्रयस्य कर्तृसंज्ञा चैत्रागच्छति इत्यत्र गमधातुः वर्तते गमधातुपात प्रधानीभूतः व्यापारः संयोगानुकूलव्यापारः तदाश्रयः कः अस्ति चैत्र तर्हि चैत्रस्य कर्तृसंज्ञा अपि प्राप्ता। इदानीं संयोगः दुष्टः वर्तते संयोगस्य अयं स्वभावः सा दुष्टः भवति द्वयोः एव संयोगः भवति यदा एकः पदार्थः भवति तदा संयोगः न भवति तर्हि अयं संयोगः ग्रामेपि वर्तते अथ च चैत्रेपि वर्तते गमधात्वर्थव्यापारजन्यसंयोगः यथा ग्रामे अस्ति तद्वत् चैत्रेपि वर्तते। ये देखिए अस्य हस्तस्य संयोगः अनेन हस्तेन सह वर्तते खलु अस्ति खलु संयोगः अस्ति न वा कस्य केन सह संयोगः अस्ति संयोगः वर्तते एवं खलु तर्हि दक्षिणहस्तस्य वामहस्तेन सह संयोगः अस्ति न वा यदि चैत्रस्य संयोगः ग्रामे वर्तते चेत् ग्रामसंयोगः चैत्रे अस्ति न वा संयोगः सर्वदा दुष्टः भवति एवं खलु भवताम् आसन्दिकया साकं संयोगः तर्हि आसन्दिकायाः भवद्भिः साकं संयोगः अस्ति संयोगः दुष्टः अतः संयोगाश्रयत्वेन चैत्रस्य कर्मसंज्ञा अपि प्राप्ता। अवगतम् वारद्वयं कथं चैत्रशब्दस्य प्रयोगः सम्भवति नाम इदानीम् एक एव पदार्थः अस्ति चैत्रः परन्तु कर्तृसंज्ञा अथवा कर्मसंज्ञा इति एका एव सम्भवेत् एका एव संज्ञा इत्युक्ते अणबुल् त्रिचौ इत्यत्र पर्यायेन कथं क्रीधातोः त्रिच् प्रत्ययः अणबुल् प्रत्ययः च प्रत्ययश्च क्रियते युगपद न भवति खलु पर्यायेन भवति न वा तर्हि पर्यायतापत्ति स्यात् चैत्र आगच्छति चैत्रं गच्छति इति कृत्वा चैत्रा चैत्रं गच्छति अवगतम् यथा यत्र विकल्पः न भवति एवं खलु एवञ्च किमपि एकं शब्दम् उद्दिश्य यदि द्वयोः विधानं भवति तदा तत्र पर्यायतापत्तिः भवति अणवुल् त्रिचौ अत्र विकल्पः वर्तते नास्ति तर्हि क्रीधातोः एकदा अणवुल् प्रत्ययः भवति तदा कारकम् एकदा त्रिच् प्रत्ययः भवति तदा कर्ता तत्र विकल्पः न भवति खलु किन्तु पर्यायता भवति न वा यतोहि एककालावच्छेदेन क्रीधातोः णवुल् प्रत्ययः त्रिच् प्रत्ययश्च भवितुं नार्हतः तस्मात् पर्यायता एकस्मात् चैत्रशब्दात् प्रथमा विभक्ति द्वितीया विभक्ति एककालावच्छेदेन न भवितुम् अर्हति इति कृत्वा पर्यायतापत्तिस्य तथा च चैत्रागच्छति चैत्रं गच्छति एवम् अवगतम् एकदा चैत्रशब्दात् प्रथमा एकदा चैत्रशब्दात् द्वितीया तदा किं भविष्यति चैत्रः चैत्रं गच्छति आगतम् धातुवाच्य प्रधानीभूत व्यापाराश्रय कर्ता इति अस्ति खलु इदानीं यज्ञदत्तः देवदत्तेन ओदनं पाचयति तर्हि देवदत्तेपि प्रधानीभूतव्यापाराश्रयः अपेक्षितः किन्तु
तत्र तु पाचयति तत्र उत्पत् विक्लित्यनुकूल व्यापारानुकूल व्यापारः अर्थः त्रिप्रधानीभूतः व्यापारः चरमः व्यापारः तदाश्रयत्वा यज्ञस्य कर्तृत्वं भवति किन्तु देवत्वस्य तु नास्ति खलु। इदानीं कर्तुः लक्षणस्य परिष्काराः वर्तन्ते अन्यान्यपि लक्षणानि वर्तन्ते। एकदा अन्यत्र क्वचित् सभायां कर्तृलक्षणस्य विचारः जायमानः आसीत्। बहुषु लक्षणेषु केचन आचार्याः दोषान् अददुः। तदा एकं लक्षणं मया उक्तं कालान् वै धात्वर्थाश्रयत्वं कर्तृत्वं। शृण्वन्तु तदा लेखनीयं कालान् वै धात्वर्थाश्रयत्वं। कालस्य भूषणसारं भवन्तः सर्वे अपठन् खलु। कालस्य कुत्र अन्वयः भवति? सर्वदा व्यापारे वा कालस्तु व्यापारे एव विशेषणम् इति मूले अस्ति। तर्हि कालस्य कुत्र अन्वयः? व्यापार यदा प्रधाना प्रधानयोः निवेशः क्रियते तदा अर्यन्तस्थले खलु भवतां क्लेशः दोषः खलु। यतोहि तत्र प्रधानीभूतस्तु चरमः व्यापारः तदाश्रयत्वेन प्रयोजककर्तुः एव कर्मसंज्ञा स्यात्, प्रयोज्यकर्तुः कर्मसंज्ञा न भवति। तर्हि यदि सः परिष्कारः उच्यते चेत् इदानीं प्रधानत्वं नाम किम्? प्रधानत्वं नाम इदन्न मुख्यविशेष्यताश्रयत्वं न प्रधानत्वम्। एवं खलु मुख्यविशेष्यताश्रयत्वं प्रधानत्वं न वर्तते, न वा अन्यानधीनत्वम्। अन्य अनधीनत्वं प्राधान्यं विवक्षितम्, अपि तु प्राधान्यम् इत्युक्ते किम्? प्राधान्यम् इत्युक्ते वैवक्षिकम्। यदा प्रथमव्यापारस्यापि प्राधान्येन विवक्षा भवति तदाश्रयत्वात् प्रयोज्यस्यापि कर्तृसंज्ञा भवत्येव, अत एव स प्रयोज्यकर्ता इति उच्यते। एवं खलु? तर्हि तदा सर्व सर्वाण्यपि कारकाणि स्वस्व आवांतर व्यापार द्वारा प्रधान क्रिया निष्पादकानि। एवं खलु? एवं सर्वमपि कारकं स्वस्व क्रियां प्रति प्रधानं भवत्येव। सर्वमपि कारकं स्वस्व क्रियां प्रति प्रधानं भवत्येव। यसा यदा यस्य भवद्भि प्राधान्येन विवक्षता विवक्षा क्रियते, यस्याः क्रियायाः प्राधान्येन विवक्षा क्रियते तदाश्रयत्वात् तस्य कर्तृसंज्ञा भवति। अतः प्राधान्यं विवक्षाधीनं। यथा देवदत्तः स्थाल्याम् ओदनं पचति खलु, यदा अधश्रयणरूपस्य अर्थस्य प्राधान्येन विवक्षा क्रियते तदा स्थाल्याः अपि कर्तृसंज्ञा भवत्येव। एवं खलु? एवं यदि उच्येत अधिश्रयणानुकूलव्यापारः तदा तु अधिश्रयणस्य प्राधान्यं न वर्तते। तर्हि कीदृशं प्राधान्यं विवक्षितं? विवक्षाधीनं प्राधान्यं विवक्षितं। तत्र हरिकारिका अपि प्रमाणभूता वर्तते। वस्तुतस्तदनिर्देश्यं नहि वस्तु व्यवस्थितं। स्थाल्या स्थाल्या पच्यते एषा विवक्षा दृश्यते यतः इति हरिकारिकापि अस्ति। इत्युक्ते विवक्षया कर्तृसंज्ञा भवति। तर्हि विवक्षाधीनमेव प्राधान्यं वक्तव्यम्। यदि एतावन्तं क्लेशं सोढुं न शक्नुवन्ति चेत् कालान्वयी धात्वर्थाश्रयत्वं कर्तृत्वं, न क्वचित् दोषः, क्वचिदपि दोषः न वर्तते। कालान्वयी धात्वर्थाश्रयत्वं, कालान्वयी इत्युक्ते कालान्वयी योग्यः यः धात्वर्थः, अत्र यः प्रथमः व्यापारः तत्र कालान्वययोग्यता अस्ति न वा? प्रथमे व्यापारे
कालान्वय योग्यता अस्ति न वा अस्ति देवदत्ता गच्छति इत्यादि प्रथमाया संयोगानुकूल व्यापार तत्र कालान्वय भवत्येव अत्र तु चरमे व्यापारे एव कालस्य अन्वयः भवति किन्तु प्रथमे व्यापारे कालान्वयस्य योग्यता अस्ति न वा अस्ति अतः कालान्वय धात्वर्थाश्रयत्वं कर्तृत्वं तदा प्रयोजकस्य प्रयोज्यस्य च कर्तृसंज्ञा सुतरां भवति एवं खलु तर्हि इदानीं चैत्र आगच्छति अस्मात् वाक्यात् कर्मत्व प्रकारक शाब्द बोधा भवतु द्वितीया न भवति द्वितीयोत्पत्तौ कर्म संज्ञा एव नियामिका वर्तते अतः द्वितीया न भवति इत्युक्तम् क्रियाजन्य फलाश्रयत्वं यदि नियामकं स्यात् तदा देवदत्ता कृष्णेन पाचयति इत्यादौ कृष्ण शब्दादपि द्वितीया भवति बीच में यदि कोई पंक्ति छूट जाए मुझे स्मरण दिलवा दीजिएगा उत्तम जी ये जिम्मेदारी आपको दे रहे माने मैं भी बुद्धि में किया हूं लेकिन हम भी मानव है हमसे भी एक दो पंक्ति इधर उधर छूट सकती है तो यथासंभव प्रयास रहता है कि न छूटे लेकिन फिर भी यदि कोई ग्रंथ भाग छूटे तो महाराज जी का आदेश है कि पूरा प्रकरण होना चाहिए तो उसमें कोई जो है पंक्ति नहीं छूटनी चाहिए तो होगा तो मुझे कृपया बता दीजिए कर्मत्व प्रकार का शाब्द बोधा भवतु छूट गया क्या हाँ कर्मत्व प्रकार का शाब्द बोधा भवतु तरही तदा वैयाकरण कुपित जब ऐसा इतना जो है प्रश्न किया कर देने के बाद में अब कर्मत्व प्रकारक शाब्द बोध हो जाए ऐसा कह दिया तो कुपित हो गया तथा व्युत्पन्ना नाम इष्टापत्ति है अगर आपको चैत्रागच्छति भवताम यदि चैत्रागच्छति इत्यस्मात् वाक्यात् चैत्र कर्मकम गमनम एतादृशः शाब्द बोधा यदि विवक्षिता वर्तते चेत् इष्टापत्ति भवतु इष्टापत्ति वर्तते भवतु चैत्र आगच्छति इत्यस्मात् वाक्यात् कस्यचिदपि चैत्र कर्मकम् गमन वर्तमान कालिकम् गमनम् एतादृशः शाब्दबोधः न भवति यदि भवतां तथा व्युत्पत्ति वर्तते व्युत्पत्ति नाम शक्तिग्रहः वाक्येपि शक्तिग्रहः भवति खलु तर्हि चैत्र आगच्छति अस्मा अस्य वाक्यस्य चैत्र कर्मक वर्तमान कालिक गमनम एतादृशे अर्थे भवताम यदि शक्तिग्रह वर्तते चेतादृश तादृशानां एतादृशे अर्थे शक्तिग्रहवताम भवताम नये शाब्द बोधा भवतु इष्टापत्ति भवति चेत भवतु यदि पूर्वमपि घट घटा कर्मत्वम आनयनम कृति इति तथा व्युत्पन्नानां नव्यनैयायिकानां शाब्दबोधः स्यात् इति पूर्वमपि उक्तं घटाकर्मत्वम् आनयनं कृति एतादृशात् वाक्यात् शाब्दबोधः न भवति किन्तु केचन प्राचीननैयायिकाः आसन् तेषां नये भवति स्म तर्हि अत्रापि यदि भवतां तथा व्युत्पत्तिः व्युत्पत्ति इत्युक्ते वाक्यस्य यदि शक्तिग्रहः अस्ति चेत् भवतां नये भवतु तदा नैयायिकः तूष्णीम् स्थितवान् न भवति खलु शक्तिग्रह न वर्तते आपादनं क्रियते स्म तदा वैयाकरणः वदति उच्यतां वा प्रकारता सम्बन्धेन धात्वर्थ फल विशेष्यक शाब्दबोधं प्रति धात्वर्थ व्यापारानधिकरण आश्रयोपस्थितिः कारणम् यदि शंका वर्तते अत्र शाब्दबोधः न भवति कर्मत्व प्रकारक शाब्दबोधः न भवति तदर्थम् अहम् एवं कार्य कारण भावं वदामि अनेन कार्य कारण भावेन कर्मत्व प्रकारक शाब्दबोधस्य आपत्ति न भविष्यति कुतः इति चेत् लघूनां छात्राणां बोधनाय केवलं वदामि भवतां तु ज्ञानम् अस्ति प्रकारे यदि शाब्दबोधः करणीयश्चेत् प्रकारता सम्बन्धेन उपस्थितिः अपेक्षते यदि विशेष्ये शाब्दबोधः चेत् विशेषता संबंध शाब्द बोधः
विषयनिष्ठ प्रत्यासत्या अथ च आत्मनिष्ठ प्रत्यासत्या द्विविधः शाब्दबोधः भवति एवं खलु शाब्दबोधः कथम विषयनिष्ठ प्रत्यासत्या प्रत्यासत्ति इत्युक्ते संबंधः विषयनिष्ठ प्रत्यासत्या शाब्दबोधः अथ च आत्मनिष्ठ प्रत्यासत्या शाब्दबोधः आत्मनिष्ठ प्रत्यासत्या यदा शाब्दबोधः स्वीक्रियते तदा शाब्दबोधः भवति केन संबंधेन समवाय संबंधे एवं खलु विषयनिष्ठ प्रत्यासत्या शाब्दबोधः अंगीक्रियते चेत् स शाब्दबोधः कुत्र भवति विषये तर्हि शाब्दबोधस्य त्रयः विषयाः भवन्ति प्रकारः विशेष्यं संसर्गः एवं खलु तर्हि यदि प्रकारे शाब्दबोधः चिकीर्षितश्चेत् प्रत्यासत्ति इत्युक्ते सम्बन्धः कः भवति प्रकारता यदि विशेष्ये शाब्दबोधश्चिकीर्षितश्चेत् सम्बन्धः कः भवति विशेष्यता तर्हि उच्यतां वा प्रकारता सम्बन्धेन धात्वर्थ फल विशेष्यक शाब्दबोधं प्रति धात्वर्थ व्यापारानधिकरण आश्रयोपस्थितिः कारणम् तर्हि अयं कार्यकारणभावः आत्मनिष्ठ प्रत्यासत्या अस्ति विषयनिष्ठ प्रत्यासत्या वा बोल नहीं रे उच्चैः वद विषयनिष्ठ प्रत्यासत्या अयं कार्यकारणभावः वर्तते इदानीं पश्यन्तु एकत्र समन्वयं दर्शयामि ग्रामं गच्छति अस्ति खलु ग्रामं गच्छति इत्यत्र ग्रामपदार्थस्य अन्वयः कुत्र वर्तते संयोगे ग्रामपदार्थस्य अन्वयः कुत्र वृत्तित्वसम्बन्धे एवं खलु तर्हि ग्रामवृत्ति संयोगानुकूलो व्यापारः इति बोधः भवति खलु इदानीं ग्रामस्य यदा वृत्तित्वसम्बन्धेन संयोगे अन्वयः क्रियते तर्हि यस्य पदार्थस्य यत्र अन्वयः क्रियते स पदार्थः विशेषणं प्रकारः भवति तर्हि यत्र अन्वयः क्रियते सः पदार्थः विशेष्यं भवति तर्हि ग्रामस्य यदि संयोगे अन्वयः चेत् प्रकारः कः अस्ति ग्रामः एवञ्च विशेष्यं किं वर्तते संयोगः एवं खलु तर्हि यदि वृत्तित्वसम्बन्धेन ग्रामपदार्थस्य संयोगे अन्वयः तर्हि अयं शाब्दबोधः कीदृशः वर्तते ग्रामप्रकारकधात्वर्थ फल संयोग विशेष्य शाब्दबोध अयम शाब्दबोध कीदृशः अस्ति ग्राम ग्राम प्रकार यदि और स्पष्ट बोलना हो तो ग्राम प्रकारक वृत्तित्व संसर्गक गम धात्वर्थ संयोग विशेष्य शाब्दबोध अयम शाब्दबोध कीदृशः वर्तते संबंधः कः अस्ति ग्राम पदार्थ केन संबंधेन विशेषणं वर्तते गम धात्वर्थ संयोगे वृत्ति तर्हि संबंध एव संसर्ग इति कथ्यते तर्हि अस्मात् वाक्यात् कीदृशः बोधः भवति ग्राम प्रकारक वृत्तित्व संसर्गक संयोग विशेष्यक स संयोगः गम धात्वर्थः वर्तते न वा अस्ति खलु तर्हि अयं शाब्दबोधः ग्राम प्रकारक वृत्तित्व संसर्गक गम धात्वर्थ फल विशेष्यक शाब्दबोध अस्ति न एतादृश शाब्दबोधं प्रति विषयनिष्ठ प्रत्यासत्या धात्वर्थ व्यापारानधिकरण आश्रयोपस्थितिः कारणम् तर्हि ग्रामः धात्वर्थ गम धात्वर्थ व्यापारस्य आश्रयः वर्तते अनाश्रयो वा अस्ति अनाश्रयः वर्तते गमधात्वर्थ व्यापारस्य ग्रामः आश्रयः अस्ति नास्ति तर्हि गमधात्वर्थ व्यापारान् आश्रय उपस्थिति इत्यस्य अर्थः गमधात्वर्थ व्यापाराश्रय भिन्नम् भिन्नः यः आश्रयः तदुपस्थितिः कारणम् तर्हि इदानीं गमधात्वर्थ व्यापाराश्रयः कः अस्ति
चैत्र तद भिन्न का वर्तते ग्राम तस्य उपस्थिति वर्तते न वा अतः ग्रामं गच्छति अत्र ग्राम प्रकारक वृत्तित्व संसर्गक धात्वर्थ फल विशेष्यक शब्द बोधा भवति चैत्र गच्छति अस्मात् वाक्यात् चैत्र प्रकारक वृत्तित्व संसर्गक संयोग विशेष्यक शब्द बोधा आपादयितुं न शक्यते यतो हि शब्द बोधा कार्यमस्ति कार्यं कदा आपादयितुं शक्यते यदा कारणं स्यात् कारणं किं वर्तते प्रकारता संबंधेन प्रकारत कार्यं कार्यं प्रकारता संबंधेन धात्वर्थ फल विशेष्यक शब्द बोधं प्रति व्यापार विषयता संबंधेन व्यापारानधिकरण आश्रयोपस्थिति कारणं चैत्रः गच्छति इत्यत्र व्यापारानधिकरणं चैत्रः वर्तते व्यापाराधिकरणं वास्ति व्यापारानधिकरणं न वर्तते व्यापारानधिकरणं इत्यस्य अर्थः व्यापाराधिकरण भिन्नं आश्रयः आश्रयः चैत्रः नास्ति व्यापाराधिकरणमेव वर्तते व्यापारानधिकरणं नास्ति तस्मात् कारणं विशेष्यता सम्बन्धेन उपस्थितिः चैत्रे नास्ति इति कृत्वा विषयता सम्बन्धेन उपस्थितिः चैत्रे नास्ति इति कृत्वा उपस्थिति रूपं कारणमपि नास्ति चैत्र प्रकारक वृत्तित्व संसर्गक गमधात्वर्थ संयोग विशेष्यक शब्द बोधः अपि न भवति अवगतम नहीं आए वासुदेव जी किम किम विषयता प्रकारता संबंधेन धात्वर्थ फल विशेष्यक बोधं प्रति प्रकारता संबंध कथम इदानीं शब्द बोधः येन संबंधेन विषय शब्द बोधः यदि विषये जननीयः भवति विषयः त्रिविधः खलु प्रकारः विशेष्यं संसर्गः शब्द बोधस्य विषयः यदि प्रकारे शब्द बोधः जननीयः तर्हि केन संबंधेन प्रकारे शब्द बोधः भविष्यति प्रकारता संबंधेन विशेष्यता संबंधेन शब्द बोधः कुत्र भविष्यति विशेष्ये विशेष्ये तर्हि अत्र ग्राम ग्रामः प्रकारः वर्तते खलु यत्र शापूर्वं कार्यं यत्र भवति तादृशस्थले समन्वयः उच्यते ग्रामं गच्छति इत्यत्र ग्रामे प्रकारे प्रकारता संबंधेन गमधात्वर्थ संयोग विशेष्यक शब्द बोधः भवति न वा भवति भवति तत्र व्यापारानधिकरण प्रकारता संबंधेन व्यापारानधिकरण आश्रय आश्रयोपस्थिति अस्ति न वा अस्ति अस्ति किन्तु चैत्रा गच्छति इत्यत्र तु कारणं न वर्तते कारणं किम् अस्ति व्यापाराश्रया भिन्न व्यापारानधिकरण आश्रयोपस्थिति केन संबंधेन विषयनिष्ठ प्रत्यासक्ति गृहीता खलु तर्हि सामान्यतया विषयता संबंधेन इति वक्तव्यम् साच विषयता अत्र किं रूपा विवक्षिता चेत् प्रकारताख्य विषयता विवक्षिता एवं खलु तर्हि इदानीं विषयता संबंधेन चैत्रे व्यापारानधिकरण आश्रय उपस्थिति अस्ति नास्ति अतः कारणमपि नास्ति कार्यमपि न जायते तस्मात् चैत्रः गच्छति अस्मात् वाक्यात् चैत्र कर्मकं वर्तमानकालिकं गमनम् इति शब्द बोधः आपादयितुं न शक्यते एवं खलु तर्हि उच्यतां वा प्रकारता संबंधेन धात्वर्थ फल विशेष्यक शब्द बोधं प्रति व्यापारानधिकरण आश्रयोपस्थितिः कारणम् इति कार्यकारण भावः अग्रे ये सब इदं तु व्याख्यातं प्रकृते चैत्रस्य प्रकृते चैत्रस्य व्यापार अनधिकरणत्वा भावात् न दोषः न दोषः इत्युक्ते कारणमेव नास्ति चेत् कारणस्य अभावे कार्यमपि न जायते अतः
इदानीं कर्मत्व चैत्र आगच्छति अस्मात् वाक्यात् कर्मत्व प्रकारक शब्दबोधस्य आपत्तिः दातुं न शक्यते अथवा कर्मत्व विषयक शब्दबोधस्य आपत्तिः दातुं न शक्यते। प्रयागस्य कर्मत्वं तु संभावितमपि न। प्रयागस्य इदानीं यत्र पूर्वं चर्चा जाता आसीत् खलु, इदानीं तु ग्रंथकारः स्वयमेव वदति प्रयागस्य कर्मत्वं तु संभावितमपि न। भवतां प्रश्नः स्यात्, गुरुजी यदि नहीं संभव था तो लिख क्यों दिए? आपके व्युत्पत्ति बढ़ने के लिए। ग्रंथकार को लिखते समय ही मालूम था कि विभाग जो है वो फल नहीं है, नहीं है तो अतः फलाश्रयत्वाभावादेव प्रयागस्य कर्म संज्ञान न प्राप्त वर्तते। तरी इदानीं किमर्थं तथा उच्यते? तरी भवतां व्युत्पत्ति वर्धनाय। यदि अत्र न लिखितं स्यात् तर्हि धात्वर्थ प्रकरणे प्रथमाकारिकायामेव फल लक्षण व्यापार लक्षण कृतं वर्तते, तर्हि अद्य अस्यां गोष्ठ्यां चर्चा न स्यात् आचार्यैः साकं खलु। एवं खलु, अतः चर्चया किं भवति? विषयस्य पुनः पुनः स्मरणं जायते, अन्यथा धात्वर्थ जो है बहुत पीछे है ना, वो सारे के सारे विषयों को चर्चा न हो तो वो धीरे धीरे जो है भूल जाता। अत्रैव अस्ति चर्चया वर्धते ज्ञानम्। बहिः हाँ, चर्चया वर्धते ज्ञानम्। एवम् एवम् चर्चया वर्धते ज्ञानम्। तर्हि चर्चया अद्य चर्चा यथा स्यात् तदर्थं कौण्डभट्टैः सह प्रयागस्य कर्मत्वापत्तिः दर्शिता। वस्तुतः प्रयागस्य कर्मत्वं तु संभावितमपि न। सत्यं, यदा वादः स्यात् तदा तत्त्वबोधः खलु। यदि जल्पवितण्ड्ये स्याताम् तदा तत्त्वबोधः न भवति खलु। अस्तु, हा, वस्तुतः इयं वादकथा। गुरुणां पार्श्वे या कथा भवति सा जल्पकथा अथवा वितण्डा कथा न भवति। अहं न एवम् इच्छामि यत् अहं स्वशिष्येभ्यः स्वकीयं विजयं न इच्छामि, केवलं शिष्याः विषयान् अवगच्छेयुः इत्येव इच्छामि खलु। भवन्तः यदि मां किमपि पृच्छन्ति चेत् विजिगीषया गुरुं विजेतुम् इच्छया भवन्तः मां न पृच्छन्ति खलु, केवलं जिज्ञासया पृच्छन्ति। अतः अयम् इयं वादकथा वर्तते। तर्हि वस्तुतः वादकथा वर्तते, अतः वादे वादे तत्त्वबोधः भवतामपि भविष्यति ममापि भविष्यति। एवं खलु, तर्हि अत्र शाब्दबोधस्य आपत्तिः अपि न वर्तते, प्रयागस्य कर्मत्वमपि कर्मत्वं तु संभावितमपि न। प्रयागस्य कर्मत्वं तु संभावितमपि न। अग्रे समभिव्याहृत धात्वर्थ फलशालित्वस्यैव क्रियाजन्यत्वेन विवक्षणस्य उक्तप्रायत्वात्। उक्तप्रायत्वात् इत्युक्ते धात्वर्थ प्रकरणे एव मया फललक्षणं दर्शितं वर्तते, अतः तच्च फललक्षणं विभागे न गच्छति, अतः विभागाश्रयत्वात् प्रयागस्य कर्मत्वमपि न संभवति। नैयायिकास्तु इदानीं चैत्र चैत्रं गच्छति अयं दोषः नैयायिकानामपि वर्तते। एवं खलु, चैत्र चैत्रं गच्छति इत्यत्र दोषवारणाय व्युत्पत्तिवादे भट्टाचार्यैः प्राचीनानान्नये नवीनानान्नये च कश्चन यत्नः कृतो वर्तते। स च यत्नः कः? तर्हि चैत्र चैत्रं गच्छति इत्यत्र चैत्र शब्दात् द्वितीयापत्तिवारणाय प्रयागात् काशीं गच्छति इत्यत्र प्रयागस्य कर्मसंज्ञा वारणाय अथवा प्रयागात् द्वितीयापत्तिवारणाय कर्मलक्षणे लक्षणस्य परिष्कारः क्रियते। कर्मलक्षणं किम्? क्रियाजन्य धात्वर्थ क्रियाजन्य फलाश्रयत्वं कर्मत्वम्। एवम् अस्ति खलु, तेषां नये परसमवेत
क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वं कर्मत्वं पर समवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वं पर समवेतत्वं क्रियायां विशेषणं चैत्रः चैत्रं गच्छति इत्यत्र चैत्र शब्दात् द्वितीयापत्तिवारणाय अथवा चैत्रस्य कर्म संज्ञावारणाय परसमवेतत्वं क्रियायां विशेषणं वर्तते प्रयागात् काशीं गच्छति इत्यत्र प्रयागस्य कर्मत्वापत्तिवारणाय धात्वर्थतावच्छेदकत्वं फले विशेषणं वर्तते एवं खलु वारणं कथं भवति इति अहं वक्ष्यामि किन्तु आद्य दोष वारणाय कुत्र किं विशेषणम् अयम् आद्यः दोषः आद्य दोषवारणाय कुत्र किं विशेषणं सम्पूर्णं लक्षणं वर्तते परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वं तर्हि आद्य दोषवारणाय क्रियायां परसमवेतत्वं विशेषणं द्वितीय दोषवारणाय फले धात्वर्थतावच्छेदकत्वं विशेषणम् एवं खलु इदानीं पश्यामः एकत्र समन्वयं पश्यामः तदनन्तरं कथं दोषस्य वारणं भविष्यति इति चिन्तयिष्यामः पर शब्दस्य अर्थः भवति भिन्नः पर इत्युक्ते भिन्नः भिन्न इत्युक्ते भेदाश्रयः भिन्न इत्युक्ते भेदः प्रतियोग्यं से नित्यसाकांक्षः भेदः कीदृशः भेदः प्रतियोग्यं से नित्यसाकांक्षो वर्तते तर्हि भेदस्य प्रतियोग्यं से नित्यसाकांक्षत्वात् अत्र भेदः किं प्रतियोगिकः विवक्षितः तर्हि उच्यते प्रत्यासत्या द्वितीया विभक्तेः या प्रकृतिः यस्मात् द्वितीया विभक्तिः चिकीर्षिता तत् प्रतियोगिक भेद एव अत्र विवक्षितो वर्तते एवं खलु पर इत्यस्य अर्थः कः भेदाश्रये तत्र भेदस्य प्रतियोग्यं से नित्यसाकांक्षत्वात् किं प्रतियोगिकः भेदः विवक्षितः द्वितीया प्रकृति प्रतियोगिकः भेदः एवं खलु तर्हि पर इत्युक्ते भिन्नः कस्मात् भिन्नः द्वितीया प्रकृतेः भिन्नः या परः तत्र समवाय सम्बन्धेन विद्यमाना या क्रिया तादृशक्रियाजन्य धात्वर्थतावच्छेदकं यत् फलं तदाश्रयत्वं कर्मत्वम् ओदनं देवदत्तः ओदनं पचति इत्यत्र पश्यन्तु द्वितीया विभक्तेः कस्मात् शब्दात् द्वितीया चिकीर्षिता ओदन शब्दात् तर्हि द्वितीया विभक्तेः प्रकृतिः वर्तते ओदन तद्भिन्नः वर्तते देवदत्तः तत्र समवायसम्बन्धेन विद्यमाना क्रिया तादृशक्रियाजन्यं फलं विक्लितिः तदाश्रयत्वं कुत्र अस्ति अतः ओदनस्य कर्मसंज्ञा भवति तर्हि परशब्देन सदा कर्ता एव ग्राह्यः एवं खलु एवम् आगतम् पर इत्युक्ते भिन्नः द्वितीया प्रकृति भिन्नः यः पदार्थः तत्समवेता या क्रिया तज्जन्यं यत् धात्वर्थतावच्छेदकं फलं तदाश्रयत्वं कर्मत्वं देवदत्ता ओदनं पचति इत्यत्र समन्वयः जातः चैत्रः गच्छति इत्यत्र परशब्देन द्वितीया प्रकृति भिन्नः ग्राह्यः तर्हि यदि द्वितीया आपादनीया वर्तते चेत् द्वितीया प्रकृतिः का अस्ति चैत्रः तद्भिन्नः चैत्रः न वर्तते यतोहि चैत्रे चैत्रभेदः वक्तुं न शक्यते एवं खलु चैत्रे चैत्रभेदः वक्तुं न शक्यते भेदस्य प्रतियोगितावच्छेदकेन साकं विरोधः यत्र चैत्रत्वं वर्तते तत्र चैत्रभेदः नास्ति एवं खलु
किम सत्यम प्रथमायाः प्रकृतिः वर्तते इदानीं परशब्देन भेदाश्रयः विवक्षितः भेदः भेदाश्रय भेदस्य प्रतियोग्यं से नित्यसाकांक्षत्वं वर्तते किं प्रतियोगिकः भेदः तर्हि तस्य पर्यवसानं कुत्र भवति परशब्देन कः ग्राह्यः यस्मात् द्वितीया न चिकीर्षिता वर्तते प्रथमा एव चिकीर्षिता वर्तते तादृशं कर्तृबोधकं पदम् एवम् आगतं खलु इदं फलितार्थकथनं इदानीं द्वितीया विभक्तिः कस्मात् शब्दात् आपाद्यमाना वर्तते तर्हि इदानीं चैत्रप्रतियोगिकभेदः ग्राह्यः चैत्रप्रतियोगिकभेदः चैत्रे नास्ति कुतः इत्युक्ते चैत्र भेदस्य प्रतियोगितावच्छेदकेन साकं विरोधः भवति यदि चैत्रप्रतियोगिकभेदः वक्तव्यश्चेत् प्रतियोगितावच्छेदनं भवति चैत्रत्वं यत्र चैत्रत्वं न वर्तते तत्रैव चैत्रप्रतियोगिकभेदः स्थास्यति चैत्रे तु चैत्रत्वमेव अस्ति अतः तत्र चैत्रप्रतियोगिकभेदः न स्थास्यति तस्मात् परशब्देन चैत्रः ग्रहीतुं अशक्यः अतः परसमवेत क्रियादन्य धात्वर्थतावच्छेदक फलसालित्वस्य चैत्रे अभावात् चैत्रस्य कर्मसंज्ञा न भवति प्रयागात् काशीं गच्छति इत्यत्र विभागः धात्वर्थतावच्छेदको न वर्तते क्रियाजन्य धात्वर्थतावच्छेदकं फलं विभागः नास्ति अतः विभागस्य क्रियाजन्य धात्वर्थतावच्छेदक इत्यस्य अर्थः धात्वर्थः गमधातोः अर्थः विभागः न वर्तते क्रियाजन्यत्वम् अस्ति विभागे किन्तु धात्वर्थतावच्छेदकत्वं न वर्तते अवगतं धात्वर्थतावच्छेदकम् इत्युक्ते धात्वर्थत्वं विभागे गमधात्वर्थत्वं नास्ति अतः क्रिया परसमवेत क्रियाजन्यत्वस्य विभागे सत्वेपि धात्वर्थतावच्छेदकत्वस्य विभागे अभावात् विभागाश्रयस्य प्रयागस्य संज्ञा न भवति तर्हि नैयायिकाः आद्यदोषवारणाय क्रियायां परसमवेतत्वं विशेषणं दीये एवञ्च फले धात्वर्थतावच्छेदकत्वं विशेषणं दीयते तथा च परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वं कर्मत्वं इति कर्मलक्षणं परिस्कुर्वन्ति नैयायिकाः उभयदोषवारणाय अत्र तावत् वैयाकरणैः आशंक्यते यत् भवद्भिः क्रियायां परसमवेतत्वं विशेषणं दत्तं तर्हि कस्यचित् दोषस्य कस्याश्चित् आपत्तिः वारणाय खलु तर्हि आपत्तिः का वर्तते कर्मसंज्ञायाः आपत्तिः अस्ति अथवा द्वितीयायाः उत्पत्तेः आपत्तिः वर्तते कस्य आपत्ति प्रथमस्थले चैत्रः गच्छति इत्यस्मिन् स्थले कस्य आपत्तिः कर्मसंज्ञायाः आपत्तिः वर्तते अथवा द्वितीयायाः उत्पत्तेः आपत्तिः वर्तते यस्याः आपत्तेः वारणाय क्रियायां परसमवेतत्वं विशेषणं दातव्यम् कर्मसंज्ञायाः आपत्ति अस्ति इति तु आपादयितुं न शक्यते यतोहि पूर्वमेव परया कर्तृसंज्ञया कर्मसंज्ञायाः बाधः भवति तस्मात् कर्मसंज्ञापत्तिवारणाय क्रियायां परसमवेतत्वं विशेषणं न दातव्यम् एवं खलु यदि द्वितीयोत्पत्तौ द्वितीयायाः उत्पत्तिवारणाय परसमवेतत्वं क्रियायां विशेषणं दीयते तर्हि इदानीं केवलं फलाश्रयमात्रेण द्वितीया विभक्तिः न भवति द्वितीयायाः उत्पत्त्यर्थत्वम् उत्पत्त्यर्थं कर्मसंज्ञा अपेक्षते केवलं क्रियाजन्यफलाश्रयत्वेन कर्मसंज्ञा न भवति अपितु कर्म द्वितीयाय क्रियाजन्य फलाश्रयत्वेन द्वितीयायाः उत्पत्तिः न भवति अपितु द्वितीयोत्पत्त्यर्थं
कर्म संज्ञा अपेक्षते एवं खलु पूर्वं द्वितीयोत्पत्त्यर्थं यदि क्रियाजन्य फलाश्रयत्वं अपेक्षते फलाश्रयत्वमेव नियामकं तदा एकः दोषः दत्तः इदानीं भिन्न प्रकारेण दोषः दीयते यदि फलाश्रय मात्रेण द्वितीयोत्पत्तिः यदि उच्येत तथा सति यथा घटं भावयति इत्यादौ घट शब्दात् द्वितीया विभक्तिः भवति तद्वत् घटो भवति इत्यत्रापि घट शब्दात् द्वितीयापत्तिः स्यात् कुतः घटं भावयति इत्यत्र फलं किं वर्तते उत्पत्तिः फलमस्ति खलु तर्हि फलाश्रयत्वेन यथा घटं देवदत्ता घटं भावयति इत्यादौ फलाश्रयत्वेन घट शब्दात् द्वितीया विभक्तिः भवति तद्वत् घटो भवति इत्यत्र भूधात्वर्थः उत्पत्ति अनुकूल व्यापार अथवा जन घटा जायते इति गृह्यता घटा जायते इत्यत्र जन धात्वर्थः उत्पत्ति अनुकूल व्यापार उत्पत्त्याश्रयः कः अस्ति घटा वर्तते तस्मात् फलाश्रयत्वं घटे अस्ति न वा अतः घटो जायते इत्यस्य स्थाने घटं जायते इति प्रयोगस्य आपत्ति स्यात् अतः फलाश्रयत्वं द्वितीयोत्पत्तौ नियामकं न वर्तते अपितु कर्म संज्ञा एव नियामिका इति वक्तव्या इदानीं चैत्रा चैत्रं गच्छति इत्यत्र चैत्रस्य तु कर्म संज्ञा एव न वर्तते अतः द्वितीयायाः आपत्त्येव नास्ति द्वितीयायाः आपत्तेः अभावे इदानीं क्रियायां परसमवेतत्वं यद् विशेषणं दत्तं तत् अनर्थकम् अवगतम् एकवारं वाचि जाइए एकवारं पठन्तु नैयायिकास्तु आद्यदोषवारणाय परसमवेतत्वं द्वितीयदोषवारणाय धात्वर्थतावच्छेदकत्वं फले विशेषणं द्वितीया वाच्यम् इति उपाददते परसमवेतत्वं धात्वर्थक्रियायाम् अन्वेति तथैव कार्यकारणभावान्तरकल्पनात् परत्वञ्च द्वितीयया स्वप्रकृत्यर्थापेक्षया बोध्यते तथा च चैत्रस्तण्डुलं पचति इत्यादौ तण्डुलान्य समवेत व्यापारजन्य धात्वर्थता वच्छेदक विक्लित्ति शालित्वात् तण्डुलस्य कर्मता शब्दबोधस्तु तण्डुल समवेत धात्वर्थता वच्छेदक विक्लित्यनुकूल तण्डुलान्य समवेत क्रियाजनक कृतिमांश्चैत्रः इदानीं चैत्रः तण्डुलं पचति अस्मात् वाक्यात् कीदृशः शब्दबोधः भवति तर्हि तण्डुलान्य समवेत देव तण्डुलान्य देवदत्त समवेत क्रियाजन्य विक्लित्यनुकूल कृतिमान देवदत्तः वर्तमानकालिकः विक्लित्यनुकूल कृतिमान देवदत्तः इति प्रथमान्तार्थ मुख्य विशेष्यकः शब्दबोधः एवं खलु तण्डुलान्य देवदत्त समवेत क्रियाजन्य विक्लित्यनुकूल कृतिमान देवदत्तः इति शब्दबोधः ते एतादृशं शब्दबोधं प्रथमान्तार्थ मुख्य विशेषकं शब्दबोधं वर्णयन्ति एवं खलु अत्र तेषां मतखण्डनाय द्वितीयायाः आपत्ति कर्मसंज्ञायाः वा आपत्ति इति भूषणसारे अस्ति सः ग्रन्थः व्याख्याता एकवारं पठन्तु तत् न रोचयामहे परसमवेतत्वादेः गौरवेण अवाच्यत्वात् अतिप्रसङ्गः किं द्वितीयायाः शाब्दबोधस्य वा नाद्यः तावद्वाच्यकथनेऽपि तत्तादव स्यात् इदानीं शृणुमन्तु यदि द्वितीयायाः आपत्तिवारणाय अत्र प्रश्नः यत् परसमवेत क्रियाजन्यधात्वर्थतावच्छेदकफलशालित्वं कर्मत्वम् एतादृशं कर्मत्वमेव द्वितीयावाच्यं वर्तते तर्हि तत्र वैयाकरणाः वदन्ति एतादृशं गुरुभूतं परसमवेतक्रियाजन्यधात्वर्थतावच्छेदकफलशालित्वं फलशालित्वरूपं कर्मत्वं द्वितीयावाच्यं न वर्तते कथं गौरवा यतोहि आश्रयापेक्षया परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलशाली अयम्
पदार्थः गुरुभूतः अस्ति न वा अस्ति तस्मात् गुरुभूतत्वात् एतादृशं कर्मत्वं फलसालित्वरूपं कर्मत्वं द्वितीया वाच्यं न वर्तते इति एकः पक्षः द्वितीयः पक्षः इदानीं क्रियायां परसमवेतत्वं किमर्थं विशेषणं दत्तम् द्वितीयायाः आपत्तिवारणाय अथवा किम् द्वितीयायाः आपत्तिवारणाय अथवा कर्मसंज्ञायाः आपत्तिवारणाय अथवा शाब्दबोधस्य आपत्तिवारणाय इति त्रिधा विकल्पः सम्भवति खलु तत्र कर्मसंज्ञायाः आपत्तिवारणाय इति वक्तुं न शक्यते परया कर्तृसंज्ञया कर्मसंज्ञायाः बाधः भवति परत्वात् बाध्यबाधकभावः भवतां नैयायिकानामपि इष्टं वर्तते परत्वात् बाध्यबाधकभावः नैयायिकानामपि इष्टः अन्यथा पश्य मृगो धावति इत्यत्र पश्य मृगो धावति इत्यत्र मृगस्य अधिकरणत्वापत्तिः यदि परत्वात् कर्तृसंज्ञया अधिकरणसंज्ञायाः बाधः न स्यात् तर्हि पश्य मृगो धावति इत्यत्र मृगस्य अधिकरणत्वापत्तिः अधिकरणत्वापत्तिः कुतः अधिकरणसंज्ञा कस्य भवति कर्तृकर्मद्वारा क्रियायाः आधारस्य अधिकरणसंज्ञा एवं खलु अत्र पश्य मृगो धावति दर्शनक्रियायां कर्म किं वर्तते का क्रिया धावति क्रिया एवं खलु मृगकर्तृक धावनस्य कर्मता सम्बन्धेन कुत्र अन्वयः दर्शनक्रियायां तर्हि दर्शनक्रियायाः कर्म किं वर्तते धावनक्रिया इदानीं यत्र कर्मद्वारा क्रियायाः आश्रयः उच्यते चेत् कर्मद्वारकः सम्बन्धः भवति न वा स्थाल्याम् ओदनं पचति अत्र विक्लित्याश्रयत्वं कुत्र वर्तते स्थाल्यां किं द्वारा ओदनद्वारा तर्हि विक्लितेः आश्रयः कः ओदनः तस्य आश्रयः स्थाली तर्हि इदानीं स्वाश्रयाश्रयत्वसम्बन्धेन विक्लितिः क्रिया इदानीं स्थाल्याम् अस्ति न वा अत्र पश्यन्तु पश्य इत्यत्र ज्ञानक्रिया वर्तते ज्ञानक्रियायाः विषयतासम्बन्धेन आश्रयः कः धावनक्रिया तस्याः क्रियायाः समवायसम्बन्धेन आश्रयः कः मृगः तर्हि इदानीं स्वाश्रयाश्रयत्वसम्बन्धेन स्वं पश्य इत्यत्र दृशधात्वर्थज्ञानक्रिया तस्य आश्रयः विषयतासम्बन्धेन धावनक्रिया तस्य समवायसम्बन्धेन आश्रयः मृगः इति कृत्वा स्वाश्रयाश्रयत्वसम्बन्धेन ज्ञानक्रियायाः आधारः कः जातः मृगः तस्य अधिकरणसंज्ञा प्राप्ता न वा इदानीं धावनक्रियायाः आश्रयः मृगः अस्ति न वा अतः धावनक्रियायाः आश्रयः मृगः अस्ति न वा तर्हि तस्य मृगस्य कर्तृसंज्ञा अपि प्राप्ता एवं खलु तर्हि कर्तृसंज्ञा अपि प्राप्ता वर्तते अधिकरणसंज्ञा अपि प्राप्ता वर्तते अत्र उभयोः संज्ञयोः अन्यत्रान्यत्र सावकाशता अस्ति इति कृत्वा परत्वात् कर्तृसंज्ञया अधिकरणसंज्ञायाः बाधः भवति एवं खलु एकदा बेङ्गलूरुनगरे सभायां परत्वात् नै बेङ्गलूरुनगरे सभायां परत्वात् कर्तृसंज्ञया अधिकरणसंज्ञायाः यदि बाधः न स्यात् एतेषां पोपट् महोदयानां शोधपत्रमासीत् खलु तस्य समीक्षार्थं
विद्वांसः आहूताः आसन्। इदानीं तत्र अहमपि आहूतः आमन्त्रितः आसम्। तर्हि यदि कारकस्थले अत्र राइट साइड कार्यं न भवति खलु, संज्ञास्थले राइट साइड लेफ्ट साइड कार्यं न भवति खलु, तर्हि मया आपादितं मया दोषः दत्तः यत् यदि संज्ञयोर् मध्ये परत्वात् उत्सर्गापवाद भावः न स्यात् तथा सति पश्य मृगो धावति इत्यत्र मृगस्य अधिकरणत्वापत्तिः, एवं खलु? कथम् अधिकरणत्वापत्तिः अस्ति इति आपादितं। तदा श्रीचरणैः अहं पृष्टः यत् विषयता संबंधेन एवं आश्रयमादाय क्वचित् अधिकरण संज्ञा प्रसिद्धा वर्तते। आपादनं कदा संभवति? यदा विषयता संबंधेन क्रियाया यः आधारः तस्य अन्य संबंधेन आधारः यदा कश्चन पदार्थः स्यात् तदा यदि तस्य अधिकरण संज्ञा यदि अस्ति तदा अत्र भवद्भिः आपादनं कर्तुं शक्यते। एवं यदि नास्ति चेत् अत्र कथम् आपादयितुं शक्यते? स्थाल्याम् ओदनं पचति इत्यादि स्थलेषु तु समवायसम्बन्धेन क्रियायाः आश्रयः वर्तते ओदनः, तस्य संयोगसम्बन्धेन आश्रयः वर्तते स्थाली। तर्हि कुत्र उदाहरणमस्ति यस्मिन् स्थले विषयता सम्बन्धेन धात्वर्थक्रियायाः आश्रयः कश्चन पदार्थः तस्य विषयतान्यसम्बन्धेन आश्रयस्य अधिकरणसंज्ञा प्राप्ता स्यात् अथवा भवति, तादृशम् उदाहरणं वद, तदा एव अत्र दोषः दातुं त्वया शक्यते इति श्रीचरणैः उक्तम्। तर्हि एकम् अहम् उदाहरणं वदामि, भवन्तः अपि बुद्धौ स्थापयन्तु। पृथिव्यां रूपं जानामि, आम्रे रसम् अनुभवामि इति प्रयोगः वर्तते। अयं प्रयोगः प्रामाणिकः अस्ति न वा? आम्रे रसम् अनुभवामि भवति न वा? अथवा आम्रे रूपं जानामि, जानामि इति त्यजतु यदि न आगच्छति चेत्, आम्रे रूपं पश्यामि भवति न वा? आम्रे रूपं पश्यामि, नहीं बोल रहे हो भैया? आम्रे रूपं पश्यामि इति प्रयोग। एसी चलने से जो है छोटू को नींद आ जा रहा है, हासार्थं ब्रवीमि, अहं जानामि भवन्तः शयानाः न सन्ति, तथापि हासः भवतु, एतदर्थम् अहं वदामि। आम्रे रूपं पश्यामि इति प्रयोगः भवति न वा? भवन्तः कुर्वन्ति न वा? अत्र आम्रस्य अधिकरणसंज्ञा कर्तव्या। कथम्? इदानीं पश्यामि इत्यत्र दृशधात्वर्थः ज्ञानं, तस्य विषयता सम्बन्धेन, इदानीं विषयता सम्बन्धेन फलाश्रयत्वादेव रूपस्य कर्मसंज्ञा वक्तव्या खलु। विषयता सम्बन्धेन ज्ञानाश्रयत्वं कुत्र अस्ति? रूपे वर्तते। अतः विषयता सम्बन्धेन ज्ञानरूपक्रियायाः आश्रयः कः? रूपम्। तस्य समवायसम्बन्धेन आश्रयः कः? आम्रम्। अतः आम्रस्य अधिकरणसंज्ञा प्रामाणिकी सप्तमी विभक्तिश्च भवति, आम्रे रूपं पश्यामि। पृथिव्यां रूप रसौ, रूप रसौ च अनुभवामि इति प्रयोगः भवति भवति। तर्हि अत्र धात्वर्थक्रियायाः विषयता सम्बन्धेनैव अधिकरणत्वं ग्राह्यं, यतो हि अत्र फलतावच्छेदकसम्बन्धः विषयतातिरिक्तसम्बन्धः न सम्भवति इति कृत्वा विषयता सम्बन्ध एव फलतावच्छेदकतया ग्राह्यः। तर्हि विषयता सम्बन्धेन क्रियायाः आश्रयः रूपं रसो वा, तस्य समवायसम्बन्धेन आश्रयः पृथ्वी अथवा आम्रम्। तर्हि विषयता सम्बन्धेन क्रियाश्रयत्वमादाय अधिकरणसंज्ञा प्रसिद्धा अस्ति। तर्हि अत्रापि मृगस्य विषयता सम्बन्धेन धात्वर्थक्रियाश्रयः वर्तते धावनक्रिया, तस्य धावनक्रियायाः समवायसम्बन्धेन आश्रयः
मृग तस्य अधिकरण संज्ञा प्राप्ता। यदि परत्वात् बाध्यवादक भावः भवद्भिः न स्वीक्रियेत तर्हि अत्र अधिकरण संज्ञायाः कर्तृ संज्ञया बाधः न स्यात्। भवति खलु आम्रे रूपं पश्यामि इति किं किं सप्तमी कुतो न भवति आम्रे रूपं पश्यामि इति सप्तमी कुतो न भविष्यति गृहस्य रूपं पश्यामि भवति खलु गृहे रूपं पश्यामि गृहे समवेतं रूपं अहं चक्षुषा पश्यामि एतादृश वाक्यार्थ बोधे किमपि बाधकं नास्ति खलु स्वीकरणीय एव तदा एव कर्मसंज्ञा भवति खलु तर्हि कर्मसंज्ञा अपि न स्यात् न न इदानीं घटस्य रूपं पश्यामि इति इदानीं रूपस्य कर्मसंज्ञा कथं भविष्यति विषयतावच्छेदक फलतावच्छेदक सम्बन्धः कः न न परम्परया इत्युक्ते रूपस्य कर्मसंज्ञा तु करणीया एव खलु तर्हि फलतावच्छेदक सम्बन्धः कः अस्ति विषयतासम्बन्धः वर्तते खलु यदि तस्य आश्रय यदि केनचित् सम्बन्धेन विवक्षितश्चेत् इदानीं स्वाश्रयाश्रयत्वसम्बन्धेन क्रियाया आश्रयः घटः भवितुम् अर्हति न वा अर्हति चेत् इदानीं अधिकरणसंज्ञा प्राप्ता षष्ठी अपि भवति कुतः यदा अधिकरणस्य शेषत्वेन विवक्षा क्रियते कर्मणः अपि शेषत्वेन विवक्षा क्रियते तदा षष्ठी तु भवत्येव कर्मादीनामपि शेषत्वविवक्षायां षष्ठ्येव भजे शम्भोश्चरणयोः मातु स्मरति इति षष्ठी भवति किन्तु सप्तमी न स्यात् इति कुतः इदानीं क्रियायाः कर्मद्वारा क्रियायाः आश्रयस्तु घटः आम्रं पृथ्वी सम्भवत्येव तर्हि सप्तमी भवतु एवं खलु भवति चेत् इदानीं विषय प्राप्ति वर्तते तस्मात् मृगस्यापि अधिकरणसंज्ञायाः प्राप्ति अस्ति अप्राप्ति वर्तते चेत् परया कर्तृसंज्ञया एव बाधा करणीया खलु तर्हि तत्र यदि संज्ञयोर्मध्ये बाध्यवादकभावः परत्वहेतुना स्वीकृतः चेत् चैत्रः चैत्रं गच्छति इत्यत्रापि परया कर्तृसंज्ञया कर्मसंज्ञायाः बाधा भविष्यति तदर्थम् इदानीं क्रियायां परसमवेतत्वं विशेषणं न देयम् आगतं खलु अतः गौरवात् फलाभावाच्च परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसादित्वं कर्मत्वं इति न स्वीकार्यम् इदम् एक द्वितीयं भूषणम् इदानीं परत्वं द्वितीया प्रकृत्य द्वितीया प्रकृति प्रतियोगिक एव परत्वं ग्राह्यम् इति भवद्भिः उक्तम् तदर्थं कश्चन कार्यकारणभावः भवद्भिः स्वीकर्तव्यः इदानीं परत्वं क्रियायामेव विशेषणं वर्तते न फले इति निर्धारयितुं न शक्यते खलु परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसादित्वं कर्मत्वं तर्हि परत्वं फले विशेषणं भवतु फले विशेषणं नास्ति क्रियायामेव विशेषणं वर्तते इति बोधनाय पुनः कश्चन अन्या कार्यकारणभावः भवद्भिः वक्तव्यस्य तथा सति भवतां नये महद्गौरवं भवति किञ्च फले प्रयागस्य कर्मत्वापत्तिवारणाय भवद्भिः परस धात्वर्थतावच्छेदकत्वं विशेषणं दत्तं तत्तु संभावितमपि नास्ति इति पूर्वमेव मया आपादितं तर्हि फले
धात्वर्थतावच्छेदकत्व विशेषणस्यापि प्रयोजनं न वर्तते क्रियायां परसमवेतत्व रूप विशेषण दानस्यापि प्रयोजनं नास्ति किंच यदि परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वं कर्मत्वमिति उच्यते तावतापि द्वितीया द्वितीयोत्पत्तेः निस्तारः न भवति यतो हि यथा घटं भावयति इत्यत्र द्वितीया विभक्ति भवति परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वेन तदवत् घटो भवति इत्यत्र क्रियाजन्य क्रियाजन्य फल फलाश्रयत्वेन घटो भवतु घटो भवति इत्यत्रापि घटस्य कर्मत्वापत्ति स्यात् यतो हि परसमवेतत्व विशेषणस्य प्रयोजनं नागतम् परसमवेतत्वं किमर्थम् कर्म संज्ञावारणाय परसमवेतत्वं विशेषणं दातुं न शक्यते अपितु द्वितीयोत्पत्तेः वारणाय इति वक्तव्यम् एतत् सर्वं दीयते तदा द्वितीयायाः आपत्ति न भवेत् खलु किन्तु तथा नास्ति घटो भवति इत्यत्र द्वितीयापत्तिः तदवस्था वर्तते अत्र द्वितीयायाः आपत्तेः वारणाय पुनः भवद्भिः कश्चन अन्यः यत्नः करणीयः तथा सति महद्गौरवं भवति तदपेक्षया क्रियाजन्य फल फलाश्रयत्वं कर्मत्वम् इत्येव परिष्क्रियताम् इति कौण्डभट्टानाम् आशयः वर्तते इदानीम् इति सारांशः परत्वं द्वितीया प्रकृति प्रतियोगिक एव ग्राह्यः तत्र कश्चन कार्यकारणभावः कल्पनीयः इति उक्तं खलु तर्हि तत्र कीदृशः कार्यकारणभावः कल्पनीयः इति श्वः कार्यकारणभावम् अथ च घटो भवति इति इत्यत्र द्वितीयायाः आपत्तिः नैयायिकानां कथं नास्ति अथ च कृष्णं देवदत्ता कृष्णेन पाचयति इत्यादौ कृष्णशब्दात् द्वितीयायाः आपत्तिः तेषां नयेऽपि कथं न भवति इति सर्वं श्वः अहं निवेदयिष्यामि वस्तुतः नैयायिकानां नयेऽपि कृष्णशब्दात् द्वितीयायाः आपत्तिः नैव वर्तते केवलं वैयाकरणैः व्युत्पत्तिप्रदर्शनाय अयं दोषः दत्तः पश्यन्तु देवदत्ता कृष्णेन पाचयति इत्यादौ यद् वैयाकरणानां नये द्वितीया कथं न भवति तर्हि किं वैयाकरणैः समाधानं दीयते गतिबुद्धिप्रत्यवशानार्थ शब्दकर्माकर्मकाणाम् इति सूत्रं नियमार्थं वर्तते तत् समाधानं नैयायिकैः अपि दातुं शक्यते खलु तर्हि नैयायिकानां नयेऽपि परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वेन फलसालित्वस्य कृष्णे सत्त्वेऽपि द्वितीयायाः आपत्तिः दातुं न शक्यते खलु न न अवगतम् न अवगतम् अङ्गीकृतं सत्यम् अङ्गीकर्तव्यमेव वारणं भवति इदानीं परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वं कर्मत्वम् इत्युच्यमाने द्वितीयायाः वारणं न भवति कुतः देवदत्ता कृष्णेन ओदनं पाचयति अत्र परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वं कृष्णे वर्तते तस्मात् कृष्णशब्दात् द्वितीयायाः आपत्तिः इति सारकृद्भिः इयम् आपत्तिः दत्ता इदानीं नैयायिकाः वक्तुं शक्नुवन्ति खलु यत् भवतां नये गतिबुद्धिः इति सूत्रं नियमार्थं वर्तते चेत् अस्माकं नयेऽपि गतिबुद्धिः इति सूत्रं नियमार्थम् अस्त्येव द्वितीयोत्पत्तौ कर्मसंज्ञायाः नियामकत्वम् अस्माभिरपि अङ्गीक्रियते अत्र कृष्णस्य कर्मसंज्ञा एव नास्ति तर्हि परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वस्य कृष्णे सत्त्वेऽपि कर्मसंज्ञकत्वस्य अभावात् द्वितीयायाः आपत्तिः नास्ति नैयायिका अपि वक्तुं शक्नोति खलु तर्हि वस्तुतः व्युत्पत्तिवर्धनाय इयम् आपत्तिः साभिः दत्ता वर्तते नैयायिकानां नयेऽपि इयम् आपत्तिः स्वरसतः न सङ्गच्छते इस दोष में उतना बल नहीं लगता इतः पूर्वमेव
यदि क्रियाजन्य फलाश्रयत्वम एव द्वितीयोत्पत्तो नियामकम स्यात् तर्हि देवदत्ता कृष्णेन ओदनम पाचयति इत्यत्र कृष्ण शब्दात् द्वितीयापत्तिः तद्दोष वारणाय कर्म संज्ञकत्वम एव द्वितीयोत्पत्तो नियामकम इत्युक्तम् एतैः अंगीकृतम् इदानीं यदि परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलसालित्वं कर्मत्वं इत्युच्यमानेपि द्वितीयायाः उत्पत्तेः वारणं न भवति पुत्र द्वितीयायाः उत्पत्तेः प्रसङ्गः तर्हि देवदत्ता कृष्णेन पाचयति इत्यत्र वक्तव्यं खलु किन्तु अत्र तु पूर्वोक्तरीत्यैव समाधातुं शक्यते खलु अतः केवलं व्युत्पत्तिवर्धनाय अयं ग्रन्थः आगतः वर्तते दोषदाने तथा स्वारस्यं ग्रन्थकर्तुः अथवा न प्रतिभाति तस्मात् यदि कस्यांचित् सभायां वक्तव्यं चेत् इयम् आपत्तिः न दातव्या केवलं व्युत्पत्तिवर्धनाय वर्तते वस्तुतः अत्र आपत्ति एव नास्ति खलु पूर्व प्रदत्त समाधानेनैव अत्र द्वितीया उत्पत्तेः प्रसङ्गः वारयितुं शक्यते तर्हि इतः परं श्वः अस्तु शान्ति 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 ॐ कृष्णार्पणमस्तु। प्रणमाम्यहम्